आप देख रहे हैं आपका अपना सिटी चैनल। ओम शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। सर्वेषाम् अत्र स्वागतम्। यथा वयं सर्वे जानीमः यत् संस्कृत सेवारतानां शिक्षकाणां राज्यस्तरीयम् इदं प्रशिक्षणम् अद्यारभ्य अत्र भविष्यति। अतः अस्य प्रशिक्षणकार्यशालायाः सत्रस्य आरम्भे उद्घाटनसत्रमिदं यत्र अस्माभिः सह अस्य संस्थायाः प्रधानाचार्याः श्रीमन्तः सुमन कुमार मिन्हास वर्याः अत्र उपस्थिताः सन्ति। अन्ये च ये अत्रत्याः अध्यापकाः सन्ति तान् सर्वान् वयं संस्कृतशिक्षकाः प्रणतिपुरस्सरम् अभिनन्दनम् अभिवादनं च निवेदयामः। सर्वादौ राष्ट्रवन्दनां कुर्मः, ततः सरस्वती मातुः वन्दनामपि कुर्मः। अतः मम अनुरोधः, सर्वे स्वस्थाने उत्थाय वन्दे मातरम् इति राष्ट्रगीतं मिलित्वा गायामः। वन्दे मातरम् सुजलां सुफलां मलयज शीतलां सस्यश्यामलां मातरं वन्दे मातरम्। शुभ्रज्योत्स्ना पुलकितयामिनीं उल्लकुसुमित द्रुमदलशोभिनीं सुहासिनीं सुमधुरभाषिणीं सुखदां वरदां मातरं वन्दे मातरं वन्दे मातरम्। धन्यवादाः। अतः पुनः निवेदयामि प्रधानाचार्य महोदयं यत्ते कृपया सरस्वती मातुः पुरतः दीप प्रज्वालनेन अस्य कार्यक्रमस्य शुभारम्भं। दीपो ज्योतिर्परं ब्रह्म दीपो ज्योति जनार्दन दीपो हरतु मे पापं दीप ज्योतिर्नमोस्तुते। शुभं करोतु कल्याणं आरोग्यं सर्वसम्पदाम् आत्मबुद्धि प्रकाशाय दीप ज्योतिर्नमोस्तुते। सरस्वती वंदना मिलित्वा
धन्यवादः। अत्र समग्र शिक्षा द्वारा स्टार्स इति एकं विशिष्टम् अभियानं यदस्ति स्टार्स प्रोजेक्ट, तन्माध्यमेन सर्वेषामपि विषयाणाम् अध्ययन अध्यापन विषयस्य ये आधारभूताः भवन्ति, शिक्षकाः, छात्राः, पुनः अस्माकं समाजस्य आवश्यकताः, तदाधारीकृत्य विषयाणां मापाङ्कनस्य निर्माणं कृतमस्ति, मॉड्यूल यत् वयं वदामः। अतः तद्दृष्ट्या संस्कृतस्यापि मापाङ्कनस्य निर्माणम् अभवत् अक्टोबर् मासे। तदनन्तरं सर्वेषामपि विषयाणां यथा क्रमः आगतः तेषां प्रशिक्षणमपि जातमस्ति। इदानीं संस्कृतस्य क्रमः, मापाङ्कने किमस्ति, तस्य लक्ष्यं किमस्ति, अवधारणा का अस्ति इत्यस्मिन् विषये तु वयं 5 दिवसेषु विस्तरेण चर्चामपि कुर्मः, आदानप्रदानमपि कुर्मः, यतोहि सर्वे अपि अनुभविनः। अत्र कोऽपि तथा नास्ति यत् प्रशिक्षणं कारणीयमस्ति, यः प्रशिक्षितः नास्ति तादृशाः अस्मिन् सभायाम्, अस्मिन् कार्यशालायां कोऽपि नास्ति। सर्वे विद्वांसः एव सन्ति, अनुभविनः सन्ति, किन्तु अद्यत्वे समाजस्य का अपेक्षा अस्ति, शिक्षकस्य कथं व्यवहारः भवेत्, कक्षायां तस्य आवश्यकताः काः सन्ति नूतने समाजे, तदाधारीकृत्य केचन बिन्दवः अत्र आगताः सन्ति। वयं सर्वे जानीमः यत् अस्माकं शिक्षानीतेः अपि नवीनीकरणं जातमस्ति। 2020 शिक्षानीति इति वयं वदामः। पुनः राष्ट्रीय सर्वेक्षणम् एकं भवति, NAS यत् वयं वदामः, नेशनल अचीवमेंट सर्वे। एवं बहुविधाः आयामाः इदानीम् अस्माकं शिक्षणे युक्ताः सन्ति। अतः तान् आधारीकृत्य अस्य मापाङ्कनस्य निर्माणं कृतमस्ति। इदानीं निर्मितं तु यदस्ति तत्तु डॉक्युमेंट अस्ति, धरातले यद् आनीयमस्ति तद् वयम् अत्र चर्चयामः। सर्वारम्भे अत्रत्य यः व्यवस्थापकः अस्ति मुख्यतया ओंकार महोदयः, ओंकार जी महोदय, अहं निवेदयामि यत् कृपया स्वागतं कुर्युः स्ववचनैः सर्वेषां। ओंकार जी, अपना नाम सुन के पता चला मुझे कि मुझे आगे बुलाया गया है। सो धन्यवाद सर। मैं ओंकार वर्मा, टीचर ट्रेनिंग इंचार्ज डाइट, लेक्चरर इंग्लिश हूँ और टीचर ट्रेनिंग इंचार्ज सेकेंडरी डाइट चंबा में समग्र शिक्षा अभियान में काम देखता हूँ। हमारे बीच में उपस्थित
हमारे संस्थान के वर्दी डिस्ट्रिक्ट प्रोजेक्ट ऑफिसर कम डिप्टी डायरेक्टर ऑफ एलिमेंट्री एजुकेशन डिस्ट्रिक्ट चंबा श्री मिनास जी, हमारे बीच में उपस्थित हमारी डाइट के सभी रिस्पेक्टेड फैकल्टी मेंबर्स, रिस्पेक्टेड master trainer, state master trainers in Sanskrit subject, and all the respected participants from all over the district, all over the state, क्योंकि ये फर्स्ट टाइम हमारी स्टेट की इस तरह की कार्यशाला हुई है, तो वी आर वेरी फॉर्चुनेट कि हमें इस तरह की कार्यशाला को ऑर्गेनाइज करने का मौका मिला। आप सभी का डिस्ट्रिक्ट चंबा की तरफ से, डाइट चंबा की तरफ से, समग्र शिक्षा अभियान की तरफ से मैं हार्दिक स्वागत करता हूं, अभिनंदन करता हूं इस 5 दिवसीय कार्यशाला में यहाँ चंबा में पधारने पर। आगे की बात जो है वो मैं बुलाना चाहूँगा हमारे डिस्ट्रिक्ट प्रोजेक्ट ऑफिसर श्री मिनास जी को कि वो कृपया आएँ और सभी का स्वागत करें और चंद शब्द जो है वो कहें। मिनास जी। सर्वप्रथम माँ सरस्वती के चरणों में मेरा सत नमन है, और यहाँ स्टेट लेवल मास्टर ट्रेनर संस्कृत विषय के विद्वान साथियों, हमारे डाइट के फैकल्टीज, डाइट लेक्चरर्स, हमारे टीचर ट्रेनिंग इंचार्ज श्री ओमकार वर्मा जी, और दूसरे टीचर ट्रेनिंग इंचार्ज हमारे अरविंद जी। सच में आज आप लोगों के बीच में आकर के बहुत खुशी हुई और बहुत अच्छा लगा कि इसकी शुरुआत जो है कार्यशाला की हमारे स्रोत व्यक्तियों ने बहुत ही अच्छे तरीके से की है। हमारे बीच में उपस्थित सभी राज्य स्तरीय स्रोत व्यक्ति जो इस कार्यशाला को संपन्न करेंगे, मैं आप सब लोगों का यहाँ पधारने पर हार्दिक अभिनंदन करता हूँ, स्वागत करता हूँ। और सच में संस्कृत विषय जो है ये विशाल ज्ञान का भंडार जो है संस्कृत भाषा में छिपा हुआ है। आप लोग तो सारे संस्कृत के विद्वान हैं, लेकिन चाहे हमारे 6 शास्त्र हों, 4 वेद हों, रामायण महाभारत गीता हो, या और भी अन्य 9 उपनिषद हैं जो मुख्य, उनमें सच में ज्ञान का भंडार आज जो कुछ भी हमारे पास है, जितने भी विषय हैं हमारे पास, चाहे साइंस के हैं, चाहे मैथमेटिक्स के हैं, चाहे हिंदी का है, चाहे सोशल साइंस का है, ये सारे के सारे जो है इन्हीं शास्त्रों से निकल करके आए हैं। लेकिन अफसोस ये होता है कि बहुत सारे लोगों ने अपने शास्त्रों को भुला दिया है, इनकी इज्जत करना भुला दी, रिस्पेक्ट करना भुला दिया, पढ़ना पढ़ाना काम हो गया। अभी कुछ 2-4 सालों से जो है इस दिशा में जो है वो नई शिक्षा नीति में भी कुछ बदलाव किए गए हैं, इनको भी तवज्जो दी जा रही है। अन्यथा संस्कृत अध्यापक को ऐसा पता नहीं ये मंत्र पढ़ने वाले हैं, भाई इनको नहीं पता कुछ भी, जबकि संस्कृत विषय में ही संपूर्ण ज्ञान जो है वहीं छुपा हुआ है। जीवन जीने की पूरी कला जो है, जीने से लेके मरने तक की सारे संस्कार जो हैं उसमें हमें मिलते हैं। तो ये कितने दिन की वर्कशॉप है? 5 दिन की है। 5 दिवसीय राज्य स्तरीय कार्यशाला है। हमारे विभिन्न जिलों से जो है संस्कृत के विद्वान यहाँ पे आए हैं, शास्त्रीय अध्यापक हमारे आए हैं। मैं उन सब का जो है स्वागत करता हूँ, और आप लोगों को इसी आह्वान के साथ कि आप 5 दिन जो है वो बड़ी कर्मठता के साथ, मेहनत के साथ, लगन के साथ जो है जो मॉड्यूल है टाइमली जो है उसके ऊपर जो चर्चा करते रहें, विचार विमर्श करें, ताकि जिस लक्ष्य के लिए जो है ये कार्यशाला हमने रखी है कि बच्चों को जो है वो संस्कृत विषय का जो ज्ञान है वो किस प्रकार से जो है वो नई शिक्षा नीति के तहत जो भी प्रावधान किए गए हैं, या गुणात्मक शिक्षा जो है बच्चों को किस प्रकार से प्रोवाइड करनी है, पहुँचाना है बच्चों तक ये ज्ञान का भंडार, उस पर जो है आप चिंतन मंथन यहाँ पे 5 दिन करें, और अपने अपने जिलों में जाकर के जो है अपनी अपनी कार्यशालाओं में जो है उसको आगे प्रचार प्रसार करेंगे। तो मैं ज़्यादा ना बोलते हुए एक बार फिर आप सब लोगों का बहुत बहुत अभिनंदन है, स्वागत है कि आप यहाँ आए, और आपको आने जाने में भी थोड़ी कठिनाइयाँ तो होती हैं, सर्दी का मौसम है, अपने आप को सर्दी से बचा के रखें। हालांकि हमने अपनी तरफ से पूरी कोशिश की है कि सराउंडिंग में जो होटल्स हैं वहाँ पे इंतज़ाम करने का प्रयास किया है, क्योंकि डाइट में ये संभव नहीं हो पाना था कि आप लोगों के लिए सर्दी में जो है हम इंतज़ाम कर पाते। गर्मी का मौसम होता तो शायद हम यहीं कर देते, लेकिन इसलिए जो है बाहर जाना पड़ा। तो मैं एक बार फिर आप लोगों का बहुत बहुत धन्यवाद करता हूँ और स्वागत करता हूँ। जय हिंद, जय भारत।
सर्वेपि स्वपरिचयं वदामः इति सर्वेषाम् अत्र इच्छा अस्ति। आदौ अहं राज्यस्रोत व्यक्ति स्टेट रिसोर्स पर्सन्स ये सन्ति तेषाम् अत्र परिचयं वदामि। डॉक्टर मनोज शैल राजकीय उच्च पाठशाला बिजंढलवान मंडीतः महोदय अत्र आगतः अस्ति। डॉक्टर अमनदीप शर्मा, श्रीमान देवर्षि अगस्त्य महोदय अपि सोलन्तः अत्र अस्ति। डॉक्टर अमित शर्मा महोदय नादोन हमीरपुरतः अत्र अस्माभिः सह अस्ति। अहं कमलकान्त गौतमः सोलनात् अत्र अस्मि। इदानीं जिलाशः अपि परिचयं तो जिलाशः अपि परिचयः भवतु एवम् अस्ति। इदानीं चम्बातः आरम्भः भवतु, यतोहि अतिथिदेवो भव भवति, अतः पूर्वं ये अतिथीनां स्वागतं कर्तुम् उद्युक्ताः सन्ति ते एव स्वस्य परिचयमपि कारयेयुः। जिला चम्बा। मैं चतर सिंह सूर्यवंशी, राजकीय उच्च विद्यालय पंजो, जिला चंबा और ब्लॉक भी मेरा चंबा है। आप सबका स्वागत, अभिनंदन। संतोष कुमारः, चम्बातः अस्मि। राजकीय उच्च विद्यालय सकरेरा तत्र संस्कृत अध्यापकः। भवतां सर्वेषां स्वागतम् अस्ति। अहं हेमसिंहः, अहं राजकीय बाल वरिष्ठ माध्यमिक विद्यालय चम्बा संस्कृत अध्यापकः अस्मि। भवतां सर्वेषाम् अभिनन्दनं स्वागतम्। मेरा नाम अमर सिंह है और मैं मूलतः चंबा से हूँ और चंबा में ही कार्यरत हूँ। संस्कृत शिक्षक परिषद चंबा की तरफ से आपका यहाँ पर हार्दिक अभिनंदन करता हूँ, स्वागत करता हूँ। आप सभी जानते हैं कि सर बहुत ही मतलब आपने सुन लिया होगा किस प्रकार से सर बहुत आस्था रखते हैं और उन्होंने बहुत आपका अच्छा प्रबंध कर रखा हुआ है। फिर भी यदि आप किसी को किसी प्रकार की कुछ तकलीफ हो या कुछ किसी प्रकार का हो तो आप हमारे से सहयोग ले सकते हैं। आपका बहुत बहुत धन्यवाद चंबा। अग्रे वयं चलामः कांगड़ा। राजकीय वरिष्ठ माध्यमिक पाठशाला स्कूल। अमन शर्मा, राजकीय उच्च विद्यालय चामुखा। गिरिराजः, राजकीय उच्च विद्यालय मंडोलः, शिक्षा खंड रक्कड़, जिला कांगड़ा। संजीव कुमारः, अहं जिला कांगड़ा डॉक्टर शिक्षा खंडे राजकीय माध्यमिक विद्यालय जकोटा कार्यरत अस्मि। मेरा नाम राजकुमार है, मैं कांगड़ा की रियायत शिक्षा खंड से हूँ। मेरे विद्यालय का नाम राजकीय उच्च विद्यालय बनाला है और 2004 से मैं संस्कृत अध्यापक के रूप में अपनी सेवाएं जो है वो दे रहा हूँ। मम नाम पुनीतः, अहम शिक्षा खंडे पालमपुर अस्मि। मम विद्यालयस्य नाम राजकीय माध्यमिक विद्यालय भरमात्। संजीव कुमारः, राजकीय वरिष्ठ माध्यमिक विद्यालय राग पालमपुर शिक्षा खंडे अस्ति, तत्र शास्त्रीय अध्यापकः अस्मि। हमीरपुर। नमो नमः, अहं नरेश मलोटिया, राजकीय उत्कृष्ट कन्या वरिष्ठ माध्यमिक विद्यालय नादौना। सर्वेभ्यो नमो नमः। हमारा राजकीय वरिष्ठ माध्यमिक पाठशाला पूर्ण कार्यरत। नमो नमः, मैं प्रकाश शर्मा, राजकीय उच्च विद्यालय नरेड़ी। सर्वेभ्यो सर्वेभ्यो नमः। डॉक्टर तेज कुमार, राजकीय माध्यमिक विद्यालय चलोखरा। सर्वेभ्यो नमो नमः। अहम् अस्मि दिलीपः, मम अस्मिन् समये कर्मस्थली हमीरपुर जनपद तत्र रङ्गस्थ वरिष्ठ माध्यमिक विद्यालये कार्यरतो अस्मि।
परन्तु मूलतः अहं चम्बातः एव अस्मि। अत्रैव पठितो अध्ययनरतो अत्रतः एव अस्मि। अतः अहं स्वपक्षतः सर्वेषां भवताम् अत्र स्वागतं करोमि। ऊना। सभी को मेरा नमस्कार। मैं रजनीश कुमार, विद्यालय राजकीय माध्यमिक विद्यालय अल्साहर, जिला ऊना, शिक्षा खंड बंगाल। धन्यवाद। ईश्वर उपाध्याय, राजकीय माध्यमिक विद्यालय लहरा, शिक्षा खंड जिला ऊना। अहम शिवपालः, राजकीय वरिष्ठ माध्यमिक विद्यालय ऊना। मेरा नाम पूनम, राजकीय कन्या उत्कृष्ट वरिष्ठ माध्यमिक विद्यालय ऊना। देवी रानी, राजकीय वरिष्ठ माध्यमिक पाठशाला नंगरा, डिस्ट्रिक्ट ऊना। मंडी। सर्वेभ्यः नमो नमः। डॉक्टर मनोहर अनमोलः, प्रवक्ता संस्कृत, मंडीतः राजकीय वरिष्ठ माध्यमिक विद्यालय गागलात् आगतः अत्र अस्मि। प्रणमामि। डॉक्टर सेवकराम, मंडी जनपदस्य करसोग शिक्षाखण्डस्य राजकीय माध्यमिक पाठशाला खनोरायां कार्यरत अस्मि। कुल्लू। हीरालाल शर्मा, हम सर्वान् सादरं वन्दे। कुल्लू जिल्लायाः आन्ने खण्डे राजकीय कन्या वरिष्ठ माध्यमिक विद्यालये सेवारत अस्मि। सर्वेभ्यो नमो नमः। प्रीतम सिंह, राजकीय उच्च विद्यालय भुलन मध्ये शास्त्री अध्यापक पदे शास्त्री अध्यापकत्वेन सेवारत अस्मि। मान सिंह, राजकीय वरिष्ठ माध्यमिक पाठशाला खंड। मैं शर्मा, राजकीय माध्यमिक पाठशाला जिया अंडर क्लस्टर गवर्नमेंट सीनियर सेकेंडरी स्कूल भूंतर। श्यामचंदः, सर्वेभ्यो नमः। श्यामचंदः, शास्त्री, राजकीय माध्यमिक पाठशाला शगोगी, अंडर कॉम्प्लेक्स गवर्नमेंट सीनियर सेकेंडरी स्कूल दलाश। मम नाम सुरेश कुमार, अहं कोल्लूतः अस्मि। वर्तमाने अहं राजकीय कन्या वरिष्ठ माध्यमिक पाठशाला सुल्तानपुरे पाठयामि। लाहौल स्पीति। सभी को सुप्रभात। मेरा नाम चिल्ले यमचिन है और मैं लाहौल स्पीति के तहसील स्पीति से राजकीय वरिष्ठ माध्यमिक पाठशाला रगनेक से हूँ। और मुझे लगता है सबसे दूर से मैं ही आई हूँ। और उम्मीद करती हूँ कि यहाँ से बहुत कुछ सीख के जाऊँगी, क्योंकि हमें इस तरह का मौका कभी मिला ही नहीं, पहली बार मिला हुआ है। बिलासपुर। संगम विद्यालय राजकीय वरिष्ठ माध्यमिक विद्यालय कदौर शिक्षा खंड झंडुता, जिला बिलासपुर में कार्यरत अस्मि। सर्वेभ्यो नमो नमः। सतीश कुमार, अहं बिलासपुर जनपदस्य झंडुता शिक्षा खण्डस्य नाम स्थाने राजकीय विद्यालये कार्यरत अस्मि। सर्वेभ्यो नमो नमः। मम विधानं विनायक शर्मा, अहं बिलासपुर जनपदस्य कुमारगंज खण्डस्य राजकीय माध्यमिक पाठशाला कोटलातः अस्मि। सर्वेभ्यो नमो नमः। मेरा नाम राकेश, हम राजकीय वरिष्ठ माध्यमिक विद्यालय जयपुर खंड झंडुता जिला सतीश कुमारः, सोलन जनपदस्य धुंदन खंड शिक्षा खण्डस्य राजकीय वरिष्ठ माध्यमिक पाठशाला बसंतपुरे कार्यरत अस्मि। नमो नमः। डॉक्टर योगेश अत्रे, राजकीय माध्यमिक पाठशाला सुजी, शिक्षा खंड कुठाड़ इति। सिरमौर। राधेश्याम, कोटा खण्डस्य निहालगढ़ विद्यालये पाठयामि। चमेल सिंह चौधरी, राजकीय वरिष्ठ माध्यमिक पाठशाला पुरवाला, कोटा साहिब जिला से। मम नाम मनोज कुमार, सिरमौर जनपदस्य रेणुकातः अस्मि। खण्डस्य राजकीय कन्या वरिष्ठ माध्यमिक पाठशाला पिपलीवाला।
नमो नमः। मम नाम प्रवीण कुमारः। अहं राजकीय माध्यमिक पाठशाला चंदोग शिक्षाखण्डस्यां कार्यरतोऽस्मि। सभी को मेरा सादर प्रणाम। दीपिका शर्मा, राजकीय वरिष्ठ माध्यमिक पाठशाला तिलोकपुर, सिरमौर जनपद। शिमला। मूलतः शिमला जनपदे राजकीय वरिष्ठ माध्यमिक पाठशाला दाड्गी इत्यस्मिन् विद्यालये शास्त्रीपदे कार्यरतो अस्मि। मम नाम डॉक्टर प्रेम प्रकाशः। अहं राजकीय माध्यमिक विद्यालय बस्तीगुना जिला शिमलातः आगतो अस्मि। सर्वेभ्यो नमो नमः। मम नाम मदन मोहन शर्मा। अहं वर्तमाने राजकीय माध्यमिक पाठशाला भगोनी शिक्षाखंड जुब्बल में कार्यरत हूँ। सर्वेभ्यो नमस्कारः। अहं गुलशन कुमारः, शिमला जनपदे राजकीय विद्यालय बराल इत्यत्र कार्यरतो अस्मि। किन्नौर। सर्वेभ्यो नमो नमः। अहं जंगचुक मेरी राजकीय वरिष्ठ माध्यमिक पाठशाला जंगी किन्नौर जनपदे अस्मि। सर्वेभ्यो नमो नमः। अहं रतन नेगी, राजकीय वरिष्ठ माध्यमिक पाठशाला रारंग किन्नौर जनपदे आगतो अस्मि। सर्वेभ्यो नमो नमः। अहं मूलाधर राजकीय उच्च विद्यालय चौरा तहसील 4 जिला किन्नौर जनपद आगतो अस्मि। सर्वेषामपि पुनः अत्र स्वागतम्। आनन्दस्य विषयः यत् सर्वेभ्यः जनपदेभ्यः कश्चन तु आगतः अस्ति एव, अतः अयं विचारः यः इदानीं 5 दिवसेषु अत्र भविष्यति, सः विचारः सर्वेषु जनपदेषु गमिष्यति, ततश्च सर्वेषु विद्यालयेषु, ततः सर्वेषु छात्रेषु गच्छेत् इति अस्माकं कामना। इदानीं प्रधानाचार्य महोदयस्य ये अस्माकम् अस्य कार्यक्रमस्य अतिथयः सन्ति, एतेषाम् अन्यानि कार्याणि सन्ति, अतः अहमेव महोदयस्य पुनः शिक्षकाणां प्रशिक्षणस्य दायित्वं येषां पार्श्वे अस्ति ओंकार महोदयस्य, अन्येषां समेषामपि अध्यापकान् धन्यवादान् वितनोमि सर्वेषां पक्षतः। उत्तिष्ठ। शुरू करो आप, है ना? ठीक है जी, थैंक यू, धन्यवाद जी आपका। आभारी हैं उन सभी अधिकारियों के जिन्होंने हमें ये मौका दिया। आप सभी का भी बहुत बहुत अभिनंदन है, आभार है, क्योंकि आप सभी जानते हैं कि जिला चंबा को ऐसा माना जाता है कि काफ़ी दुर्गम क्षेत्र है, दूर दराज है, और यहाँ पे पहुँचना या यहाँ पे इस तरह की ट्रेनिंग जो है वो स्टेट लेवल की ऑर्गेनाइज करना, आई थिंक जो है वो एक सपने के जैसा लगता है। जैसे ही मैम सोनिया मैम ने हमें कहा कि सर आप पहले तो हमें सोशल साइंस की ऑर्गेनाइज करने के लिए कहा था कि आप सोशल साइंस की ट्रेनिंग करवाइए चंबा में, तो हमने हाँ कर दिया। उसके बाद जो सोशल साइंस के जो मास्टर ट्रेनर थे उन्होंने मना कर दिया कि नहीं जी चंबा तो बहुत दूर है, कौन जाएगा चंबा, तो इस तरह से वो नहीं हो पाई। उसके बाद संस्कृत का भी उन्होंने ऑफर दिया कि इस तरह से संस्कृत की है, तो मैंने बोला मैम आप पहले KRP से बात कर लो, कहीं वो भी बाद में मुकर ना जाए। तो उन्होंने बात की और आपके साथ ऐसी बात हुई और आप एग्री हुए, इसके लिए आपका बहुत बहुत धन्यवाद है। और संस्कृत अध्यापकों ने ऐसा एक स्टेप लिया है, तो आप इसके लिए बहुत ही बधाई के पात्र हैं कि आप चंबा आने के लिए एग्री हुए और हमें ये मौका मिला, आपकी वजह से हमें ये मौका मिला। तो ऑर्गेनाइज करना चंबा में हमारे लिए डेफिनेटली बहुत मुश्किल काम है यहाँ पे, क्योंकि सबसे पहली बात तो है कि एक कॉम्पैक्ट वेन्यू हमें चंबा में नहीं मिलता है कहीं भी, कि जहाँ हम एक ही स्थान पे ट्रेनिंग, लॉजिंग, बोर्डिंग, एवरीथिंग जो है वो हमें एक ही जगह मिल जाए, वो पॉसिबल नहीं हो पाता है चंबा में। दूसरी बात ये है कि आना जाना भी बहुत मुश्किल है। चंबा पहुंचना अपने आप में बहुत बड़ी बात है, क्योंकि हम शिमला जाते हैं, हमें तो हर 1 महीने के बाद शिमला जाना पड़ता है।
तो बहुत मुश्किल होता है, पर इस बार शिमला वाले भी हमारा दर्द समझेंगे। चंबा से शिमला कितनी दूर है, तो आप सोचेंगे 1 महीने के बाद 2 महीने के बाद हमें तो जाना ही पड़ता है, कोई ये मीटिंग कोई वो मीटिंग, तो हम बार बार बोलते हैं कि हमारा भी कभी वेन्यू चेंज कर दिया करो भी, कभी धर्मशाला कर दो, कभी हमीरपुर कर दो, बट वो नहीं हो पाता है। बट इस बार जो टीचर ट्रेनिंग सेकेंडरी की हुई है, आई थिंक वो डिफरेंट वेन्यूज़ पे हुई है, सभी के लिए बराबर सा रहा है। कभी हमीरपुर हुई, कांगड़ा हुई, बिलासपुर हुई, है ना। तो ये आई थिंक संस्कृत की चंबा में रखी गई है, तो सभी के लिए बराबर जो है वो आने जाने का यहाँ पे रहा है। तो हमने 3 होटल्स जो है वो आपके लिए अच्छा नहीं लगेगा, तो कैसी भी समस्या हो रहने की, खाने की, पीने की, आने जाने के लिए भी हमने ट्रांसपोर्टेशन का कर दिया है, ताकि आपको कोई दिक्कत ना हो कि भी आप गाड़ियों में आपको आना पड़े या पर्सनल गाड़ियाँ यूज़ करनी पड़े। तो वो भी हमने परेशानी आपकी जो है वो दूर कर दी है। आपको यहाँ आना है, यहाँ से जो है वो पिकअप आपका 5 बजे होगा होटल तक। तो इस तरह की व्यवस्था हमने DPO सर हमारे उनके ये बड़े हमारे एनर्जेटिक हैं सर, को जैसे बोला जाता है सर ऐसा करना है तो बिल्कुल हाँ, कोई बात नहीं, करो आप जैसे मर्जी करो, बट आप करो। तो मतलब हमें किसी तरह की कोई दिक्कत नहीं होती है, परेशानी नहीं होती है ऑर्गेनाइज करने में। बाकी डाइट का जो हमारा पूरा स्टाफ है उनका पूरा हमें कोऑपरेशन मिलता है हर एक काम में। मेरे बिल्कुल नज़दीक के सहयोगी हैं अरविंद जी, जो TTI एलिमेंट्री हैं यहाँ पे, उनके पास एलिमेंट्री का चार्ज है। तो हम मिलजुल करके जो है वो इस तरह का ऑर्गेनाइज़ करते हैं, उनका साथ जो है वो हमेशा मुझे मिलता है। हम जो भी हमारी इवेंट्स होती हैं साथ में रहती हैं। हमारे बीच में डॉक्टर कविता बिजलवान जी हैं, जो कि डाइट में ही कार्यरत हैं एजुकेशन के पद पर। तो मैडम भी इस तरह के कार्यक्रम जो भी होते हैं बहुत इंटरेस्ट लेते हैं और बहुत कोऑपरेट करते हैं, बहुत ही मोटिवेट करते हैं कि हाँ इस तरह का कार्यक्रम जो है वो होना चाहिए, ताकि चंबा का नाम भी कहीं ना कहीं जो है वो हमें दिखे। तो साथियों, इन्हीं शब्दों के साथ मैं ज़्यादा समय आपका नहीं लूँगा, क्योंकि हमारे KRPs जो है वो मुझे लग रहा है कि बहुत ही कुछ ले करके आप लोगों के साथ जो है वो शेयर करने वाले हैं। बहुत बड़ा मॉड्यूल है। अब बाकी ट्रेनिंग्स में हम 2 शब्द बोल भी देते थे, पर यहाँ पे हम कुछ भी नहीं बोल पाएंगे संस्कृत में, क्योंकि ना तो हमें कुछ आता है और ना ही हमें कुछ ज्ञान है संस्कृत का। तो अभी पूरी कार्यशाला जो है वो हमारे KRPs के हवाले रहेगी। तो आप सभी का एक बार से पुनः धन्यवाद। बाकी मैनेजमेंट को लेकर के, अरेंजमेंट को लेकर के किसी भी तरह की कोई भी परेशानी हो तो मैं अरविंद जी, हम सभी यहीं हैं। आप कभी भी मेरा नंबर आपके पास है, आप कॉल कर सकते हैं 24/7, रात को दिन को कभी भी। तो हम हमेशा आपके लिए जो है वो तत्पर रहेंगे। 5 दिन हम आपके साथ चाहते हैं कि अच्छे से जो है वो हम अनुभव जो है वो यहाँ से ले करके जाएँ। सो थैंक यू वेरी मच। तो मैं रिक्वेस्ट करूँगा हमारे KRPs महोदय से कि वो आए और आगे की जो भी कार्यवाही है उसको स्टार्ट करें। थैंक यू सर। आरम्भः भवति। यथा वयं सर्वेपि परस्परं परिचिताः एव, सर्वे अपि जानन्ति यत् यदा कार्यशाला भवति, यः प्रशिक्षकः भवति, यः प्रशिक्षु भवति, तयोर्मध्ये यदि सौहार्दसम्बन्धः भवति तदा एव तस्याः कार्यशालायाः समाप्तिः सम्यक् भवति, गुणवत्तापूर्ण भवति। अतः अस्माकं गणस्य, यः गणः समग्र शिक्षा द्वारा निर्धारितः अस्ति, एवं नास्ति यत् वयं सर्वे श्रेष्ठाः स्मः, अस्माभिः किमपि पाठनीयमस्ति, न, वयम् अस्मिन् प्रकोष्ठे ये स्मः सर्वे श्रेष्ठाः, समानाः, सर्वे समानाः स्मः। किन्तु कश्चन गणः एकः निर्धारितः येन कार्यक्रमस्य सञ्चालनं सम्यक् भवेत्। अतः तद्दृष्ट्या एकः गणः, तस्य गणस्य या अपेक्षा, ताः अपेक्षाः प्रस्तोतुं निवेदयामि मनोज शैल महोदय। ओम सर्वचैतन्य रूपां तामाद्यां विद्यां च धीमहि बुद्धिं यानः प्रचोदयात्। अस्यां पावनभूमौ शिवस्य शक्त्याः च पवित्रभूमौ भवतां सर्वेषां
हार्दं स्वागतम्। समग्र शिक्षा हिमाचल प्रदेश शिक्षायाः स्तरे गुणवत्तायुक्त शिक्षार्थं कार्यं करोति। तदर्थं विद्यालयेषु ये विषयाः सन्ति तेषां मापाङ्कनं निर्मितं तथा च शिक्षकाणां प्रशिक्षणं जायते। अस्मिन् क्रमे संस्कृतस्य अपि प्रशिक्षणं भवेत्, संस्कृतस्य अपि मापाङ्कनं भवेत्। एतदर्थं बहुकालात् समग्र शिक्षा द्वारा प्रयासः कृतः, परन्तु कदाचित् सफलता न प्राप्ता। अस्माकं सौभाग्यं यत् अस्मिन् क्रमे अस्माकं चयनं जातं तथा च एतत् महत् कार्यं सम्पादितं। प्रायः 11 वर्षाणि जातानि सेवायां संस्कृत शिक्षकाणाम् एतादृशं प्रशिक्षणं न भवति स्म। विद्यालयेषु वर्तमानसमये काः अपेक्षाः सन्ति, कथं तासां समाधानं भवेत्, तत्सर्वं मापाङ्कने के चम्बायां कारयितुम् इच्छामः। मया उक्तं बहु उत्तमम् अस्ति, यतोहि किमर्थं वागर्थाभिः सम्पृक्तम्। इदं संस्कृतं वाणी अर्थस्य च समागमः और शिवस्य भूमि मातुः पार्वत्या भूमि। तो संस्कृत कार्यस्य शुभारम्भः अस्यां भूमौ भवेत् चेत् उत्तमं कार्यं। अतः अस्माभिः सह स्वीकृतिः प्रदत्ता यत् चम्बायामेव कार्यशाला भविष्यति। तो मापाङ्कनम् अस्ति। 5 दिवसेषु वयम् अत्र राष्ट्रीय मापाङ्कनं निमित्तम् अस्ति। तो राष्ट्रीय उपलब्धि सर्वेक्षणं यद् भवति त्रिवर्षानन्तरं, तो तस्य आधारेण एव अस्य मापाङ्कनस्य निर्माणं जातम् अस्ति। वर्तमानयुगं शैक्षणिक प्रविधौ वयं पश्यामः, निरन्तरेण समयानुगुणं शिक्षायाः क्षेत्रे परिवर्तनानि जायमानानि सन्ति। संस्कृत शिक्षकेभ्यः शिक्षाशास्त्रस्य अपेक्षित परिणामानां सिद्ध्यर्थं शिक्षकाणां गुणवत्ता संवर्धनाय च समय समय प्रशिक्षणस्य आवश्यकता भवति। यतोहि तकनीकी युगः, अतः शिक्षायां तकनीकी प्रयोगः अपि आवश्यकः। तो मापाङ्कनस्य ये बिन्दवः सन्ति, कार्यशालायाः ये बिन्दवः सन्ति, तेषु मूलभूतं माध्यमिक स्तरे संस्कृत पठनस्य आवश्यकता तथा च माध्यमिक स्तरे संस्कृत शिक्षणस्य आवश्यकता। अनन्तरं अधिगम आधारितानां प्राप्त परिणामानां कृते अस्माकं परामर्श आधारिता NCERT द्वारा या शैक्षणिक सामग्री अस्ति तस्याः मूल्यांकनम् अवलोकनं तद् आधारेण कथं पाठनम्, एतत् सर्वम् अस्माभिः अस्यां कार्यशालायां समायोजनं करणीयम् अस्ति। यतोहि समयः बहु अभवत्, अतः कालस्य रक्षणम् अपि करणीयं। विषयाः बहवः सन्ति, अतः केवलं यथा कमलकान्त महोदयेन उक्तं यत्र अस्यां कार्यशालायां विद्वतायाः श्रेष्ठतायाः च विषयः नास्ति। वयं सर्वे समानाः एव। अद्य वयम् अस्मिन् मञ्चे स्मः, श्वः भवन्तः सर्वे अस्मिन् मञ्चे भविष्यन्ति। स्वस्व जिलासु अस्माभिः गत्वा एव प्रशिक्षणं देयम् अस्ति। तत्र भिन्न भिन्न विद्यालयेभ्यः शिक्षकाः आगच्छन्ति। अतः धरातले अस्माभिः किं नेयम् अस्ति, वयं स्वस्व जनपदेषु गत्वा शिक्षकेभ्यः किं दद्मः, एषः मुख्यः विषयः अस्ति। एतद् अभिलक्ष्य एव अस्माभिः मिलित्वा उत्तमानां अंशानां समायोजनम् अत्र करणीयम् अस्ति। एवं नास्ति कः कश्चित् उत्तमः अस्ति कश्चित् उत्तमः नास्ति, विषयः एषः अस्ति एव न। वयं सर्वे समानः। मापाङ्कनं निर्मितम् अस्ति। मापाङ्कने अन्यत्र किम् भवेत्, कथं वयं स्वस्य श्रेष्ठतमं दातुं शक्नुमः। अतः तदर्थं सार्थक चर्चा अस्माभिः करणीया। आवासीय कार्यशाला अस्ति, आवासीय कार्यशालायाः उद्देश्यं पूर्णं भवेत्। तथा च वयं स्वस्व जनपदेषु गत्वा संस्कृत शिक्षणं संस्कृत माध्यमेन भवेत्। संस्कृतस्य यः प्रभावः अस्ति
तथा च कदाचित् या कापि मानसिकता अस्ति कि कठोरं वा तत् वयम् अपसारयामः। अतः मम निवेदनम् अस्ति भवतां कृते या कापि अत्र कार्यशालायां समस्याः भवन्ति एतदर्थं मम दायित्वम् अत्र निर्धारितम् अस्ति। भवन्तः या कापि समस्या भवति मम पार्श्वे भवन्तः कथयिष्यन्ति, अनन्तरं तस्याः समाधानं वयं कुर्मः। अतः भवतां सर्वेषां स्वागतम् अस्ति। अत्र वयं 5 दिवसेषु भिन्न विषयाः सन्ति। तकनीकी विषयाः, शैक्षणिक विषयाः, कथं पद्यपाठनं, कथं गद्यपाठनं, वैयाकरण अंशाः सर्वे अत्र समाविष्टाः सन्ति। तो भवतां सर्वेषां सार्थक चर्चा अत्र भवतु इति अहं निवेदयामि। एतदेव मम अपेक्षा अस्ति, तथा च समग्र शिक्षा हिमाचल प्रदेशस्य अपेक्षा अस्ति इति उक्त्वा एव विरमामि। जयतु संस्कृतं, जयतु भारतम्। मापाङ्कनस्य प्रतिलिपि आगता स्यात्, आगमिष्यति च। एतदेव मापाङ्कनम् अस्ति, यस्मिन् अस्माभिः 5 दिवसानां कृते के विषयाः भवेयुः तत्सर्वम् अत्र सज्जीकृतम् अस्ति। एते विषयाः समग्र शिक्षा द्वारा निर्धारिताः सन्ति। यथा वयं जानीमः, काले काले निष्ठा इति प्रशिक्षणमपि जायमानम् आसीत्। पुनः तदनन्तरं शिक्षानीतौ केचन प्रमुखाः विषयाः संस्कृतस्य कृते अथवा भाषायाः कृते समाविष्टाः सन्ति। तत्रापि संस्कृतस्य कृते महत्वपूर्णः विषयः वर्तते भारतीयकलानां संस्कृतेश्च संवर्धनं भाषा शिक्षण द्वारा। संस्कृत शिक्षण द्वारा कथं भारतीयकलानां संवर्धनं स्यात्, कक्षायां तत् संवर्धनं कथं स्यात्, यदि वयं प्रायोगिक विषये, प्रैक्टिकल प्रायोगिक विषये चिन्तयामः तर्हि कक्षायां गत्वा अध्यापकस्य कृते पाठ्यक्रमस्य छात्राय दानं, सम्प्रेषणम् एतदेव महत्कार्यं भवति। यदि अस्माकं कक्षायां 20 छात्राः सन्ति तर्हि तत्रापि वर्गाः भवन्ति, सर्वेषां स्वस्य एकः स्तरः भवति। तस्मिन् स्तरे अस्माभिः अवतरणीयं भवति। सर्वेषां कृते समान शिक्षा भवतु तदपि अवधेयं भवति। अतः एतादृश्यः बह्व्यः समस्याः अस्माकं कक्षेयाः भवन्ति, तासामपि वयम् अत्र विमर्शः कुर्मः। आदौ प्रतिदिनं विषयस्य इतः उपस्थापनं भवति केवलं, यतोहि अस्माभिः पुनः इतः गत्वा जिलास्तरे प्रशिक्षणं दातव्यमस्ति। अतः अस्माभिः अत्र अवधानं करणीयं यत् ये विषयाः अस्मिन् मापाङ्कने सन्ति तेषां विषयाणां विषये यदि अस्माकं परामर्शः स्यात्, उत्तमम् उदाहरणं स्यात्, यत् उदाहरणम् इतः वक्ता न वदन् अस्ति तर्हि कृपया तदपि सूचयतु। यतोहि अनुभवः कस्य कियान् अस्ति इति वक्तुं न शक्यते। परिस्थितयः कियन्त्यः आगच्छन्ति इत्यपि वक्तुं न शक्यते। अतः स्वस्य अनुभवस्य प्रकाशने कृपया भवतां सर्वेषामपि अयं गणः सर्वदा स्वागतं करोति। इदानीं शिवको अस्माकं दूरवाणी शान्ता भवतु, मौनं भवतु, ध्वनि मा भवतु, तथा च विषयोपरि अस्माकं दृष्टि भवेत्। यतोहि अस्माभिः स्वजनपदेषु गत्वा एव अस्य विषयस्य उपस्थापनं करणीयमस्ति। अतः निवेदनमस्ति यत् वयं दत्तावधानेन एतद् विषयस्य अवगमनं कुर्मः, ताकि अनेन सहजतया उपस्थापनं भवतु। पुनः निवेदनं, दूरवाणी अस्माकं शान्त स्तरे भवतु, ध्वनि मा भवतु। ॐ शारदा शारदां भोज वदनां वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्
सरस्वती महाभागे विद्ये कमललोचने विद्यारूपे विशालाक्षी विद्यां देहि नमोस्तुते। अस्यां पंचदिवसीय संस्कृत कार्यशालायां विविध जनपदेभ्यः समागतानां सर्वेषाम् अपि संस्कृत अध्यापकानाम् अस्मिन् सत्रे अहं स्वागतं विहरामि। सर्वप्रथम अत्र विषयः अस्ति राष्ट्रीय शिक्षा नीति 2020। तर्हि तत्र राष्ट्रीय शिक्षा नीतिः संस्कृत भाषा च इति विषयम् अवलम्ब्य का अपेक्षाः वर्तमान समये सन्ति, भविष्ये च संस्कृतात् का अपेक्षाः सन्ति, तेषां सर्वेषां वर्णनम् अस्मिन् अस्माभिः कृतं वर्तते। वयं जानीमः मानवजीवनं निरन्तरं गतिशीलम् अस्ति एव। यथा यथा समयस्य परिवर्तनं भवति, समयपरिवर्तनेन साकं मानवस्य आवश्यकता अपि परिवर्तिता भवन्ति। यदि वयं प्राचीनकाले गच्छामः तर्हि कदाचित् भाषा या शिक्षणं मौखिकरूपेण प्रचलितम् आसीत्। समयः गतः तद् शिक्षणं कदाचित् पाषाणलेखनं धातुपत्ररूपेण कदाचित् भोजपत्ररूपेण अग्रे गतः। वर्तमान समयः यदा वयं पठन्तः स्मः तदापि जानीमः यत् या शिक्षणपद्धतिः या पद्धत्या प्रयुक्ता आसन् तत्र अपेक्षा आसीत् यत् वयं पठामः। पठनम् एकमात्रं मुख्यम् उद्देश्यम् आसीत्। तस्मिन् काले जनाः नाम यदि वयं शैक्षिक उपलब्धि या साक्षरता दरम् इति पश्यामः तर्हि साक्षरता दर न्यूना आसीत्। जनाः येन केनापि कारणेन कथमपि पठेयुः इति आवश्यकता आसीत्। समयः परिवर्तितं गतः। इतः पूर्वं यदि वयं स्वकीय स्वतन्त्रताकालात् यदि वयं जानीमः तर्हि मेघालय शिक्षा पद्धति यस्य उद्देश्यम् एकमात्रम् आसीत् भारतीयानां केवलं बौद्धिक विकासः एव आसीत्, न तु स्वविषयस्य अध्ययनं कुर्वन्तः स्मः। तदाधारेण एव पाठ्यपुस्तके निर्मितेषु पाठेषु अन्ते ये प्रश्नानि आसन् तेषु प्रश्नेषु एव केचन प्रश्नाः आगताः भवन्ति स्म। तान् पत्रेषु विलिख्य अथवा परीक्षायां विलिख्य यानि अंकानि वयं प्राप्तं कुर्वन्तः स्म तदाधारेण एव अस्माकं मूल्याङ्कनं भवति स्म। परन्तु वर्तमान यदा भारतः स्वतन्त्रः अभवत् तदनन्तरम् एका आवश्यकता अनुभूता यत् कथं भारतस्य शिक्षणपरम्परा एवमेव भविष्यति। तदाधारेण अनेकाः शिक्षानीतयः कथं च परिवर्तनं भवितुं शक्यते, के परिवर्तनानि अपेक्षितानि सन्ति, समाजस्य वर्तमान अपेक्षा का सन्ति, भविष्ये च का आवश्यकता भविष्यन्ति, तेषाम् आकलन माध्यमेन शिक्षानीतयः अत्र प्रयुक्ताः भवन्ति। 1986 तमे वर्षे या शिक्षा नीति प्रयुक्ता आसीत् तस्य पाठ्यक्रमं वयं पठन्तः स्मः, पाठयन्तः स्मः अपि। परं भविष्ये ये छात्राः एते विषयाः सन्ति यत् तेषां नैपुण्यम् अनिवार्यम् अस्ति। कुत्र यदा वयं पठन्तः स्मः तस्मिन् काले एकं ब्लैकबोर्ड इति माध्यमेन चौक माध्यमेन एव प्रायशः शिक्षण प्रशिक्षण परम्परा चलति स्म। वयमपि जानीमः अस्माकमपि यदा शिक्षणं कार्यं जातम् अथवा वयं पाठयामः अपि स्म तदपि जानीमः तत् प्रश्नानाम् उत्तराणि लेखनीयानि भवन्ति स्म। अथवा पाठान्ते ये प्रश्नाः भवन्ति स्म तेषु एव प्रश्नानि आगच्छन्ति स्म। तत्र बालकः किं करोति स्म, रटन्त माध्यमेन प्रश्नानाम् उत्तराणि ददाति स्म, येन तस्य सर्वांगीण विकासः, बौद्धिक विकासः, संज्ञानात्मक विकासः, मानसिक विकासः कथं भवेत्, तस्य बाह्यिक मौखिक परंपरा या भाषा या एक मुख्य उद्देश्यम् अस्ति। भाषा से भवति या व्यवहारे भवति
यदा शिक्षकाः समर्थाः भविष्यन्ति तदेव छात्राः समर्थाः भविष्यन्ति। छात्रशिक्षकयोः समर्थेन पुनः एकं नूतनं संस्कृतभाषा नूतनं समाजस्य अपेक्षा पूर्तिये या भाषाया अपेक्षा भविष्यन्ति सा भाषा समाजे आगमिष्यन्ति। तर्हि अहम् अग्रे गच्छन्नस्मि। संस्कृतभाषायाः का राष्ट्रीय शिक्षा नीति इति अत्र संस्कृत विषये किं किं प्रोक्तं वर्तते तद्विषये जानीमः। मध्ये मध्ये केचन वार्तालाप प्रसङ्गाः अपि आगमिष्यन्ति यत्र भवतां सुझाव इति अपेक्षिताः भविष्यन्ति। जानीमः राष्ट्रीय शिक्षा नीति इति अत्र किं प्रोक्तम् अस्ति। बेचते इत्यस्य के मार्गदर्शक सिद्धान्ताः सन्ति तर्हि सर्वप्रथमम् आदौ वयं जानीमः। मार्गदर्शक सिद्धान्ताः सन्ति ये व्यापक परिवर्तनाय अपेक्षिताः सन्ति। सर्वप्रथमम् अस्ति विद्यालयात् बहिः जीवने सह ज्ञानस्य संयोजनं। वयं यानि अपि पुस्तकानि पठामः तेषु पुस्तकेषु विद्यमानानां पाठानां विषयाणां च न केवलं परीक्षा पर्यन्तम् एव अवधानं भवेत् परन्तु ते विषयाः अस्माकं जीवने कुत्र कुत्र प्रयुक्ताः भविष्यन्ति कथं च वयं तेषां प्रयोगं कुर्मः ते अस्माकं जीवने कथं परिवर्तनं या अस्माकं जीवने कुत्र कुत्र च प्रयुक्ताः भविष्यन्ति इत्यस्य मुख्य उद्देश्यं भविष्यति। यत् पाठ्यपुस्तकेषु वयं पठामः तस्य समाजे कुत्र उपयोगः भवति। प्रथमम् उद्देश्यम् अस्ति राष्ट्रीय शिक्षा नीतिः यत् ज्ञानं केवलं पुस्तकीयम् एव न भवेत् परन्तु तद् ज्ञानं समाजे कुत्र कुत्र प्रयुक्तम् अस्ति तस्य ज्ञानं तस्य प्रयोगं तस्य विश्लेषणं तस्य ज्ञानं च भी छात्रेभ्यः भवेत् एव। शिक्षा कंठस्थ शिक्षण व्यवस्थायाः मुक्तं भवेत् इति निश्चयः वयम् अपि जानीमः। इतः पूर्वं यदा वयं पठन्तः स्मः तदापि अस्माभिः दृष्टमस्ति यत् MVD इति माध्यमेन वयं केचन प्रश्नानां स्मरणं कुर्वन्तः स्मः तान् प्रश्नान् एव परीक्षाकाले परीक्षासु लिखन्तः स्मः केवलं रटनमाध्यमेन तस्य कुत्रापि प्रयोगः न भवति। यदा वयं पठन्तः तत् परीक्षायां लिखित्वा तदनन्तरम् अस्माकं जीवने तस्य कुत्रापि प्रयोगः न भवति। या का अस्मासु विद्यमाना या ऊर्जा शक्ति आसीत् तस्य अस्माभिः रटने यादृशः प्रयोगः कृतः तस्य प्रयोगं केवलमात्रं परीक्षायां लेखन मात्रम् एव भवति स्म परन्तु तस्य कुत्रापि जीवने प्रयोगः न भवति स्म। वयं जानीमः कंठस्थीकरण व्यवस्थायाः माध्यमेन समाजे तादृशः प्रबुद्धाः जनाः या येषां बौद्धिक स्तरः मानसिक स्तरः उन्नतः भवेत् तादृशः जनानाम् अभावः समाजे विद्यमानः अस्ति। जनाः पठनानन्तरमपि किं कुर्वन्ति अहं किमपि न जानामि अहं केवलं पठनानन्तरं रटनम् एतदेव जानामि परन्तु समाजे तस्य उपयोगः कथं किमपि कार्यं कर्तुं तस्य क्रियान्वयनं कर्तुं शिक्षायाः कर्तुं न जानाति स्म। अतः शिक्षा कंठस्थीकरण शिक्षण व्यवस्थायाः मुक्ता भवेत् इति शिक्षा नीतेः मार्गदर्शक सिद्धान्तेषु अन्यतमः अस्ति। पाठ्यक्रमस्य विकासः कथं भवेत् तथापि उक्तमस्ति यथा बालकाय सर्वतोमुख विकासस्य अवसरः प्रदत्ता भवेयुः येन सः पाठ्यपुस्तककेन्द्रितः न भवेत्। बालक पाठ्यपुस्तके किम् अस्ति तद् अनिवार्यं नास्ति। पाठ्यपुस्तके इतर तत् सम्बद्ध विषयाः के सन्ति तान् तैः विषयेषु साकं छात्रस्य कथं सम्बन्धः भवेत् सः पाठ्यपुस्तके विद्यमानं ज्ञानं बहिः समाजे कथं प्रदर्शयेत् तस्य प्रयोगं समाजे कथं भवेत् तस्य शारीरिक बौद्धिक मानसिक सर्वतोभावेन वर्तमानकाले 360 डिग्री मूल्यांकनम् इति प्रचलितमस्ति। अंतः प्रक्रिया बाह्य प्रक्रिया माध्यमेन तस्य विकासः कथं भवेत् तस्य विषये पाठ्यक्रमस्य विकासः भवितः कृतः अस्ति। परीक्षायाम् अधिकं रुचिर्लाभनं स्यात् कक्षायाः क्रियाकलापैः सह तस्य सम्बद्धः भवेत्। वयं जानीमः यदि परीक्षायाम् अधिक लचीलापनं स्यात् इति कथनस्य भावः अस्ति। परीक्षायां केवलं पाठ्यपुस्तके ये समागताः विषयाः पाठ्यपुस्तके ये विषयाः भवन्ति स्म तेषां माध्यमेन प्रश्नपत्राणां निर्माणं न भवेत्। प्रश्नानां निर्माणं समाजे यत्र कुत्रापि ये विषयाः ये
तेषां व्यवहारिक पक्षानाम् उन्नयनं कुर्वन्ति तेषां कथं परीक्षायाम् उन्नयनं भवेत् परीक्षासु अपि तादृशाः विषयाः एव अपेक्षिताः भवन्ति तस्य वाचिकौशलसंवर्धनाय मानसिककौशलसंवर्धनाय लेखनकौशलसंवर्धनाय सर्वतोभावेन तस्य विकासाय तस्य ये यानि क्रियाकलापानि तस्य छात्रस्य सन्ति तेषां सह परीक्षायाः मूल्यांकनं भवेत् तदर्थं वयं वर्तमाने जानीमः अपि छात्रस्य क्रियाकलाप आधारितम् एव तस्य मूल्यांकनं भवेत् परीक्षापत्रं केवलं नाम मात्रं लिखितरूपेण एव भवेत् परन्तु परीक्षा मौखिकरूपेण अपि भवेत् तस्य सर्वतोभावेन यथा वयम् आकलनं कुर्मः तस्य आचारपक्षं व्यवहारपक्षं सामाजिकपक्षं च आकल्य एव तस्य मूल्यांकनं भवेत् तस्य क्रियाकलापः समाजे तस्य सम्बन्धः सर्वतोभावेन तस्य मूल्यांकनं भवेत् इति अत्र अधिकः प्रयासः कृतः अस्ति। संस्कृतशिक्षायाः मुख्यधारायां योजनम् एकं मुख्यं विषयमस्ति। संस्कृते वयं जानीमः वयं भारतीयः संस्कृते विद्यमानं ज्ञानं जानीमः भारतवर्षे तादृशं किमपि विशिष्टं कार्यं न भवति यत् संस्कृतेन सह सम्बद्धः न भवेत् अतः समाजे विद्यमानाः परम्पराः अस्माकं विचाराः अस्माकं भावाः अस्माकं ज्ञानम् अस्माकं विज्ञानं यद् विद्यमानमस्ति तस्य आधुनिकैः विषयैः सह कथं संयोजनं भवेत् तस्य विषये अपि राष्ट्रीयशिक्षानीतेः चिन्तनं विहितमस्ति यत् संस्कृतभाषा कथं प्रत्येकेन विषयेन सह युक्ता भवेत् तदर्थं संस्कृतं मुख्यधारायाः योजनम् एकं संस्कृत राष्ट्रीयशिक्षानीतेः मार्गदर्शक सिद्धान्तेषु अन्यतमः अस्ति संस्कृतस्य मुख्यधारायां योजनम्। पुनः सर्वेषां राष्ट्रीयशिक्षानीति विंशतिः तत्र संस्कृतं च इत्यस्मिन् कालांशे सर्वेषां पाठं स्वल्पम् अभिनन्दनं च विहित्य स्वकीयं कार्यम् अग्रेसरामि। संस्कृत शिक्षायाः मुख्यधारायां योजनं संस्कृतं मुख्यधारायां कथं भवेत् इति विषये के विचाराः राष्ट्रीयशिक्षानीतौ उपस्थापिताः सन्ति तान् जानीमः। तत्र उक्तमस्ति संस्कृतस्य सांस्कृतिकं वैज्ञानिकं च महत्त्वं विचार्य संस्कृतं न केवलं संस्कृत विद्यालयेषु अथवा संस्कृत विश्वविद्यालयेषु एव सीमितं भविष्यति अपितु मुख्यधारायां तस्य समावेशः भविष्यति। संस्कृते वयं सर्वेपि जानीमः न केवलं संस्कृतभाषारूपेण एव समाजे विद्यमानमस्ति परन्तु ज्ञानरूपेण विज्ञानरूपेण अथवा ज्ञानस्य विज्ञानस्य वा तादृशं किमपि अङ्गं नास्ति यत् संस्कृते नास्ति। अर्थशास्त्रं भवेत् खगोलशास्त्रं भवेत् कामशास्त्रं भवेत् अन्यः कोऽपि विषयः यस्य भावात्मकं सामाजिकं मानसिकं प्रत्येक पक्षस्य विश्लेषणं संस्कृतभाषायां निहितं वर्तते परन्तु वर्तमान समाजे संस्कृत विद्यालयेषु संस्कृत विश्वविद्यालयेषु संस्कृत महाविद्यालयेषु एव तस्य वास्तविक स्वरूपं किम् अस्ति तत्र एव वयं संस्कृतं जानीमः अन्यथा विद्यालयेषु महाविद्यालयेषु संस्कृतस्य यत् रूपम् अस्ति तत् केवलं भाषारूपम् एव अस्ति। अग्रिमे शिक्षानीतिः कथ्यते यदा संस्कृत विंशति शिक्षानीति अनुसारं यदा भविष्यति गणितेन साकं गणितस्य सम्बन्धः अर्थशास्त्रेण साकं अर्थशास्त्रस्य सम्बन्धः यत्र नूतन विषयाः सन्ति तेषां समक्षे संस्कृतं कथम् अस्ति तेषां साकं योजनेनैव संस्कृतभाषा मुख्यधारायाम् आगमिष्यति। तदनुगुणं वयं पश्यामः अपि विश्वविद्यालयेषु महाविद्यालयेषु अपि संस्कृतस्य कथम् उन्नयनं भविष्यति तदर्थमपि प्रयासः प्रचलितः अस्ति। अग्रिमे उच्च विद्यालयेषु उच्च शिक्षासु अपि त्रिभाषा सूत्ररूपेण विकल्परूपेण पृथक् न पाठ्यते। एवं वयं जानीमः त्रिभाषा सूत्र माध्यमेन संस्कृत केवलं विकल्प माध्यमेन छात्राः स्वीकुर्वन्तः स्म। केषुचित् राज्येषु तु भाषा अनिवार्या आसीत् परम् अधिकतरेषु राज्येषु संस्कृतभाषा विकल्परूपेण आसीत्। तर्हि तत्र विद्यमानं गणितं खगोलशास्त्रं दर्शनं नाटकं योगम् इत्यादिभिः समकालीने प्रासङ्गिके विषयैः सम्बद्धं भविष्यति। एते विषयाः यः समाजे वर्तमाने समाजस्य अपेक्षानुरूपं
संस्कृते विद्यमानाः सन्ति तेषु विषयेषु ते विषयाः एव संस्कृते भविष्यन्ति तान् अनुरूपमेव संस्कृतभाषायाः शिक्षणं भविष्यति संस्कृतविषयेषु भाषारूपं तु भविष्यति एव साकमेव गणितविषयं खगोलविषयं दर्शनविषयं नाटकं योगं ये वर्तमान समाजस्य अपेक्षानुसारं कार्यं कुर्वन्तः समाजे वयं पश्यामः समाजस्य अपेक्षानुरूपं यानि कार्याणि कुर्वन्तः स्मः ते विषयाः अपि संस्कृतपाठ्यक्रमे भविष्यन्ति एव तेषां भविष्यति किं कथं तत्र पाठ्यक्रमः भविष्यति शिक्षायां संस्कृत विषयेषु चतुर्वर्षीयं बीएड उपाधि द्वारा बहुसंख्यायां संस्कृत शिक्षाणां कृते मिशन मोड अंतर्गतं व्यावसायिक शिक्षा प्रदत्ता भविष्यति संस्कृत क्षेत्रे यथा अन्यत्र अस्ति चतुर्वर्षीयं बीएड इति उपाधि शिक्षाशास्त्री उपाधि भविष्यति तत्र एकं मिशन मोड इति अंतर्गतं व्यावसायिकं शिक्षणं न केवलं पाठनमात्रम् एव भविष्यति परन्तु संस्कृते यत्र कुत्रापि व्यवसायस्य सम्भावना उपलब्धा भविष्यति ते विषयाः व्यवसायरूपेण कथं वयं तेषाम् उन्नयनं समाजे कुर्मः कर्तुं शक्नुमः तेषां कृते अपि प्रशिक्षणम् अत्र मिशन मोड माध्यमेन भविष्यति इति अत्र संकल्पना कृता अस्ति शिक्षास्तरे अपेक्षा वयमपि जानीमः संस्कृतं वयं सर्वेपि पठन्तः सन्ति पाठयन्तः अपि सन्ति संस्कृतं समाजे कथं प्रचलति विषयातादृशाः भिन्ना वर्तते विषयाः तु ते भवन्ति सर्वत्र विषये तु शिक्षाशास्त्रस्य विषयः भाषा संस्कृतं विषयाः शिक्षाशास्त्रस्य समानाः भविष्यन्ति परन्तु एकं तत्र अन्य उल्लेखः आगतः अस्ति व्यावसायिकरूपेण तस्य प्रयोगं वयं कुत्र कुत्र कर्तुं शक्नुमः तस्य कृते अपि प्रशिक्षणं भविष्यति एका नूतना अवधारणा अस्ति एकम् यतोहि इतः पूर्वं वयं संस्कृतं पठामः बीएड माध्यमेन पठामः तस्य पाठन इतरक्षेत्रेषु कुत्र तस्य प्रयोगः भवति तस्य ज्ञानम् अस्माकं कृते नास्ति केवलं पाठनरूपेण वयं तस्य व्यावसायिकं प्रशिक्षणं लब्धवन्तः स्मः परन्तु भविष्ये अन्यत्र यदि सम्भावना सन्ति तेषां कृते प्रतिव्यवस्था चतुर्वर्षीय पाठ्यक्रमे भविष्यति कुत्रचित् अत्र उल्लेखः अस्ति एव संभावना कुत्र कुत्र सन्ति यथा योगस्य अस्ति कथं किं प्रकारेण च भेदः तत्र अग्रिमे परिष्कारस्य का अपेक्षा सन्ति परिष्कारस्य का अपेक्षा वयं भाषा शिक्षकाणां शिक्षणशैल्यां परिवर्तनस्य आवश्यकता वर्तते वयमपि जानीमः पाठयन्तः स्मः संस्कृतं कथं प्रचलति अन्याः भाषाः या समाजे विद्यमानाः सन्ति द्वितीय संस्कृतं वयं जानीमः प्राथमिकी भाषा नास्ति मातृभाषा नास्ति समाजे तस्य प्रयोगः नास्ति समाजे केवलं संस्कृत भाषा कुत्र अस्ति अध्यापकस्य पार्श्वे अस्ति अथवा केवलं पाठ्यपुस्तके अस्ति छात्रस्य कृते द्वौ एव एतादृशौ स्रोतौ स्तः यतः सः संस्कृतस्य ज्ञानम् अर्जयति एकः शिक्षकः अन्यः पाठ्यक्रमः पाठ्यपुस्तकं वा अध्यापकः संस्कृतकक्षायां यदा गच्छति तदा किं करोति प्रायशः संस्कृतमयं वातावरणम् अस्माकं कक्षायां न्यूनम् एव भवति वयं जानीमः भाषायाः चतुर्षु कौशलेषु एकः अस्ति श्रवणम् एकम् इन्पुट् डिवैस् अस्ति यस्य सम्बन्धः ध्वनिविज्ञानेन साकम् अस्ति यदा वयं संस्कृतेन वदामः संस्कृतस्य शब्दाः कर्णानां माध्यमेन इन्पुट् माध्यमेन तस्य शरीरे गमिष्यन्ति ते शब्दाः यदा एकं शब्दकोश रूपेण तस्य शरीरे तस्य मस्तिष्के विद्यमानाः भविष्यन्ति ते शब्दाः एव भाषारूपेण बहिः आगमिष्यन्ति तदेव छात्राः संस्कृते वदनस्य कथनस्य च प्रयासः करिष्यति अन्यथा कोऽपि उपायः नास्ति समाजे संस्कृत आगच्छेत् यदि
अध्यापकः संस्कृतमाध्यमेन वदिष्यति तद् अनुगुणं छात्रः एकं शब्दं द्वितीयं शब्दम् एकं वाक्यं द्वितीयं वाक्यं क्रमानुसारं सः वदिष्यति। अन्यथा यावत् पर्यन्तं छात्रः संस्कृतस्य श्रवणं न करिष्यति, केवलं पठनस्य सम्बन्धः लेखने में भवति, सः लेखने निपुणः भवितुं शक्यते। भाषायां के पाठ्यपुस्तके यदा पठनं करिष्यति सः पठनस्य सम्बन्धः लेखनेन साकं वर्तते, किमपि तस्य ध्वनिविज्ञानेन साकं सम्बन्धः नास्ति। वयमपि जानीमः अस्माकं परितः यदा बालः स्वल्पः भवति तत्रापि वयं जानीमः भवति किं सः किमपि कुत्रापि भाषायाः शिक्षणं न लभते, परं स्वस्यां मातृभाषायां सः पूर्णतया तस्य अभिव्यक्तिः करोति, तस्य मनोगतान् भावान् प्रकटयति, संवेगान् प्रकटयति, क्रोधावसे क्रोधं प्रदर्शयति, प्रसन्नतावसे प्रसन्नतां प्रकटयति, उल्लासस्य उल्लासस्य तस्य पूर्ण स्वरूपं भवति। परम् एतादृशं संस्कृतादि भाषासु तथा न भवति, यतोहि अस्माकं शैली किम् अस्ति, वयं कक्षासु गत्वा आदौ संस्कृतस्य पङ्क्तिं वदामः, अनन्तरं तस्य अनुवादम्, अन्ते तस्य पार्श्वे किं गतम् अनुवादः। हिंदी भाषायां तस्य विषयस्य ज्ञानं तु जातं, परन्तु तस्य बहिर्गमनं कथं भविष्यति, यदि अन्तिम परिणामः हिंदी भाषायाम् अस्ति, सः तस्य अभिव्यक्तिः हिंदी भाषायां सारल्येन कर्तुं तु शक्यते, परन्तु संस्कृतभाषायां तस्य तादृशप्रकारेण न भवितुं शक्यते यथा सः हिन्दीभाषायां मातृभाषायां तस्य, परं तस्य कृते वातावरणनिर्माणस्य आवश्यकता वर्तते। अस्माकं संस्कृत शिक्षण शैल्यां किञ्चित् परिवर्तनस्य आवश्यकता वर्तते। एतादृशानि कार्याणि जो यत् 5 दिवसात्मकः 10 दिवसात्मकः वा प्रशिक्षणं भविष्यति, भविष्ये अपि अपेक्षितमस्ति सर्वेषाम् अध्यापकानां कृते प्रतिवर्षं 10 दिवसात्मकः प्रशिक्षणः भविष्ये अपि एवमेव भविष्यति। तद् तेषां योग्यतानाम् उन्नयनार्थम् एव प्रशिक्षणं भविष्यति। तत्र शैलीषु कथं परिवर्तनं भवति, अत्र वयम् अस्य अभ्यासं कुर्मः, तदनन्तरं कक्षायां कुर्मः। येन शनैः एक प्रयासेन तु कदापि न भविष्यति, शनैः एतत् परिवर्तनं भविष्यति। यदा परिवर्तनं भविष्यति तर्हि संस्कृतस्य उन्नयनम् अवश्यमेव भविष्यति। भाषाशिक्षणं पुस्तकाधारितं न भवेत्, तत्तु अनुभव आधारितं भवेत्, यस्मिन् संवादस्य अन्तर्क्रियायाः क्षमतायाः विकासस्य च अवकाशः भवेत्। अनुभवदायी बालकेन किं दृष्टम्, अस्माभिः किं दृष्टं, तस्य किम् अनुभूतं, तस्य विश्लेषणस्य, तस्य प्रतिपादनस्य, तस्य वर्णनस्य क्षमता छात्रेषु भवेत्, अस्मासु अपि भवेत्। अनुभवं संवादस्य क्षमता तथा च अन्तर्क्रियायाः यदि वयं परस्परं मिलामः, अस्मासु के भावाः सन्ति, वयं तस्य भावान् वयम् अवगच्छामः संस्कृतमाध्यमेन, ते अस्माकं भावान् अवगच्छेत इत्यस्य एतादृशी क्षमतायाः विकासः संस्कृतस्य मुख्यं लक्ष्यं भविष्यति। सम्प्रति शिक्षणं कीदृशं प्रचलति तदपि जानीमः। सम्प्रति भाषा शिक्षणं केवलं व्याकरण साहित्य आधारितम् एव वर्तते, परन्तु भविष्ये व्याकरण साहित्य आधारितम् एव न भवेत्, अपितु विस्तृत संभाषण शिक्षणस्य रूपत्वेन प्रयोगस्य आवश्यकता वर्तते। विस्तृत रूपेण संभाषणस्य आवश्यकता अस्माकं कृते अपि अस्ति, ताकि यतोहि संस्कृत केवलं व्याकरण सम्मतम् एव भाषा एव न भवेत्, अशुद्ध्या भविष्यन्ति। वयमपि जानीमः नूतनशब्दानां परिचकारे यदा वयमपि वदामः कुत्रापि दोषाः स्थास्यन्ति एव। यदा प्रथमं पर्याये वयं चलनस्य आरम्भं कुर्मः तदपि वयं पश्यामः स्खलनं तु भवति एव, पतनमपि भविष्यति, स्खलनमपि भवति, परन्तु शनैः एतादृशः समयः आगमिष्यति यदा वयमपि संस्कृतभाषायाः प्रयोगे समर्थाः भविष्यन्ति, छात्राः अपि समर्थाः भविष्यन्ति। छात्राः न केवलं लक्षणान् पठित्वा उदाहरणानि पाठ्यपुस्तकात् एव उच्चारयेत, तस्य प्रयोगं तादृशी क्षमता भवेत् या लक्षणानुरूपं स्वस्य श्लोकस्य निर्माणं कुर्यात्, तदा संस्कृतभाषायाः स्वपाठनस्य उद्देश्यं पूर्णं भविष्यति। छात्राः विशेषः किम् अस्ति,
काव्यपाठादिषु कल्पना वर्णन विश्लेषण आदि प्रयोगानां व्याख्याने समर्थः करणीयः। किं केवलं काव्यपाठादिषु के पठित्वा केवलं लेखनमात्रं न भवेत्, तस्य वर्णनं स्वस्य शैल्यां कुर्यात्, तस्य विश्लेषणं कुर्यात्, किं शुद्धं किम् अत्र सम्यक् उक्तम् अस्ति, किम् असम्यक् उक्तम् अस्ति, किमत्र परिमार्जनं भवितुं शक्यते, किमत्र अन्यत् भवितुं शक्यते, यत् इस अत्र नास्ति योजितुं किं शक्यते, विश्लेषण आदि प्रयोगानां व्याख्याने सः समर्थः भवेत्। एतस्य आवश्यकता वर्तते। बालकापि एवमेव न भवेत्। कालिदासस्य अभिज्ञानशाकुन्तलम् एव पठेत्। स्वस्य अभिज्ञानशाकुन्तलम् अहं कथं लेखितुं शक्नोमि, नूतनः सृष्टि नूतनः काव्य सृजनं तदेव भवितुं शक्यते यदा अस्माकं शिक्षणशैल्यां परिवर्तनं भविष्यति। नो चेत् नोट्स् परम्परा, लेखन परंपरा, रटन परंपरा एव भविष्यति। तर्हि तादृशाः परिणामाः एव भविष्यन्ति। यथा वयं समः पठन्तः स्मः, किं पठितम् अस्ति शास्त्रीयकक्षायां, किं पठितमस्ति सर्वं विस्मृतमस्ति। केवलं पाठ्यपुस्तकं तस्य अनुवादः एव अस्माकं पार्श्वे अस्ति। वयमपि जानन्तः केचन विद्वांसः सन्ति येषां किञ्चित् भिन्नाभ्यासः अस्ति, तं सर्वेषां स्थितिः मम सदृशी एव भविष्यति। भवति किं प्रत्येक यदा शिक्षणस्य त्रयः मूलबिन्दवः सन्ति। एकः छात्रः, द्वितीयः विद्यालयः, तृतीयः अध्यापकः। यदा छात्रः अस्माकं पार्श्वे संस्कृत शिक्षणार्थम् आगच्छति, ततः पूर्वमेव तस्य पार्श्वे स्थानीय बोली, स्थानीय भाषा भवति, यस्मिन् सः सर्वथा अंतर्क्रियां करोति, वदति, अवगच्छति, आलोच्यति, तर्कयति। एक छात्रस्य एतत् ज्ञानं विद्यालये सर्वथा उपेक्षितं भवति। यदा सर्वं जानन् अपि छात्रः तस्य भावान् यदा वयं तस्य समाजे विद्यालये वा कुत्रचिदपि आवश्यकता नास्ति इति मत्वा एव वयं स्वकीयं शिक्षणम् आरम्भं कुर्मः। किम् यतोहि विद्यालये किम् अस्ति, तस्य पूर्वज्ञानस्य किमपि महत्त्वं न दीयते। पुस्तकात्मकं ज्ञानं शिक्षायाः मूलम् आधारं स्वीकृतमस्ति। यत् पुस्तकेषु लिखितम् अस्ति तदेव अन्तिमं परिणामं, तदेव अन्तिमं सत्यम् अस्ति इति मत्वा एव वयं पाठयन्तः स्मः। एतस्याः विचारधारायाः परिवर्तनस्य आवश्यकता वर्तते। यतोहि छात्रे यदा छात्रः संस्कृतं पठनार्थम् अस्माकं पार्श्वे अस्ति, इतः पूर्वं न जाने कुत्र तेन संस्कृतस्य विषये तेन श्रुतमस्ति। संस्कृतस्य मन्त्रान् अपि सः यदा कदाचित् मन्दिरे गच्छति कुत्रचित् अपि सः तस्य प्रयोगं करोति एव, परन्तु तस्य ज्ञानस्य वयं कुत्रापि उपयोगं न कुर्मः। एतत् अस्माकं अध्यापकेषु एकः नूतनचिन्तनस्य आवश्यकता वर्तते। तस्य के एतादृशाः शब्दाः संस्कृतस्य सन्ति, येषां छात्राः स्वकीयगृहे इतरक्षेत्रेषु वा तस्य प्रयोगं करोति। तेषां माध्यमेन, तेषां छात्रस्य शब्दानां माध्यमेन वयं कथं स्वकीयं ज्ञानं यत् तस्मै दातव्यम् अस्ति अग्रे नेतुं शक्नुमः। एतस्य आवश्यकता वर्तते एतादृशस्य चिन्तनस्य। यतोहि स्थानीय बोलीं अध्यापकः एतादृशः अस्ति, यः स्थानीय बोलीं यः बालकः भवति तामपि जानाति, पुस्तके किं लिखितम् अस्ति तां भाषाम् अपि जानाति। यतोहि पुस्तकस्य ज्ञानं, पुस्तकस्य भाषां च सर्वोच्चं परं करोति। किं पुस्तकस्य ज्ञानम् एव सर्वोच्चं मन्यमानः। सा पुस्तकं ज्ञान आधारेण एव पाठयति। पुस्तकज्ञानस्य आधारेण तस्य मूल्यांकनं करोति। सा किमपि भवेत्, किमपि कुर्यात्, किमपि तस्य प्रयोगं कुर्यात्, परन्तु यदि तस्य प्रयोगं पुस्तकानुगुणं नास्ति तर्हि तस्य छात्रस्य अध्ययनस्य या छात्रस्य व्यावहारिकपक्षस्य किमपि महत्त्वम् अस्माकं कृते नास्ति। यतोहि अस्माकं कृते पुस्तकीयं ज्ञानम् एव अन्तिमं लक्ष्यम् अस्ति। यतः छात्राय आवश्यकता वर्तते छात्रस्य व्यावहारिकपक्षस्य वयम् आकलनं कुर्मः। तस्य कथं वयं स्वशिक्षणे तथा च मूल्यांकने अपि, न केवलं शिक्षणे एव मूल्यांकने अपि तस्य व्यावहारिकपक्षस्य कुत्रचित् अवकाशः भवेत्, येन सः अग्रे गत्वा अपि
तम स्वकीयम् उन्नतं पक्षम् अग्रे नयेत एतत् आवश्यकं वर्ते अति आवश्यकं वर्ते अस्माकं शैल्यां चिन्तनं परम्परां परिवर्तनस्य केचन बिन्दवस्ते यत्र वयं चर्चामपि कुर्मः एतत्तु सामान्य उद्देश्यः आसन् संस्कृत 20-20 शिक्षानीतौ परम् इतोपि अतिरिक्तं संस्कृतभाषायां नूतन शिक्षा नीति आधारेण अन्यासु भाषासु किं चिन्तनं प्रचलितम् अस्ति तेषां सार्धं संस्कृतस्य कथं समन्वयः भविष्यति यत् अन्यासु भाषासु प्रचल्यमानम् अस्ति तथा तदेव सर्वं संस्कृतभाषायां कथं प्रचलेत अस्माभिः अपि चिन्तनीयम् अस्ति। केचन बिन्दवः अस्ति ये पोजिशन् पेपर् नूतन शिक्षा नीतौ इत्यत्र आगामिनि काले यत् शिक्षा नीति आधारेण पाठ्यक्रमः भविष्यति तेषु पुस्तकेषु भविष्यति अस्माकं पुस्तकेषु अपि भवेत् तत् तुलनात्मकम् एव लिखितम् अस्ति। निर्देशस्य माध्यमं सार्वजनिक निजी विद्यालयों गृहभाषा मातृभाषा संस्कृतभाषा वा इति कथं सुनिश्चितं भवेत्। निर्देशस्य माध्यमं सर्वप्रथमम् अस्ति कि निर्देशस्य माध्यमं किं भवेत् संस्कृतभाषा भवेत् निजी भाषा भवेत्। एकं मुख्य अस्माकं कृते चैलेंज एव अस्ति निजी विद्यालयेषु संस्कृतभाषायाः कथं प्रयोगः भवेत् यतोहि एतु आङ्ग्लभाषां ये प्राथमिकतारूपेण आनयन्तः सन्ति तर्हि एतादृशासु परिस्थितिषु अस्माभिः संस्कृतं कथम् उपस्थापनीयम् एतद् अस्माकं चिन्तनमस्ति। शिक्षणमाध्यमरूपेण संस्कृतभाषा कथं प्रयुक्ता भविष्यति माध्यमरूपेण कथं संस्कृतभाषायाः प्रयोगं वयं कर्तुं शक्नुमः। अन्यत्र च अन्यभाषाणाम् अतिरिक्तविषयाणां चयनं क्रमणं च कथं भवेत् ये द्वितीय अथवा बहुभाषिकता विकसिता भवेत्। अन्य एतदपि अस्ति वर्तमानकाले अपेक्षा कास्ते भारते यदि वयं वसामः तब एकस्य एव भाषया तस्य व्यवहारं प्रचलितुं न शक्नोति। तस्य कृते एका भाषा द्वितीय भाषा तृतीय भाषा वा यदि वयं वदामः बहुभाषिकतायाः आवश्यकता वर्तते। राष्ट्रीयस्तरे अन्तर्राष्ट्रीयस्तरे क्षेत्रीयस्तरे वा क्षेत्रीयस्तरे भिन्ना भाषा राष्ट्रीयस्तरे अन्य भाषा अन्तर्राष्ट्रीयस्तरे का भाषा और तत्र ये विषयाः सन्ति ये पाठ्यक्रमे सन्ति तत्र केन माध्यमेन केन रूपेण च तेषां विषयाणां संस्कृते अवगमनं भविष्यति इत्यस्य विषये अपि अस्माभिः चर्चा करणीया अस्ति। यतोहि मुख्यम् अस्ति माध्यम भाषा। वर्तमाने अपि वयं पश्यामः केचन बिन्दवः एतादृशाः अपि भवन्ति यत् अस्माकम् अधीनाः न भवन्ति तत् अग्रे अपि चर्चां कुर्मः। बहुभाषिकतायाः दृष्टिकोणः कथं भवितुमर्हति बहुभाषिकता अस्माकं कक्षासु कथं प्रासङ्गिका वर्तते। बहुभाषिकता निश्चयेन अस्माकं कक्षासु प्रासङ्गिकता वर्तते यतोहि छात्राः किं मातृभाषाम् अवगत्य अस्माकं पार्श्वे आगच्छति वयं संस्कृतं पठामः संस्कृतानन्तरं सः कुत्र गच्छेत् यतोहि संस्कृते विद्यमानं ज्ञानं समाजे अपि प्रसारयेत् तदर्थं का एकः शिक्षकः बहुभाषाणां सञ्चालनं कर्तुं शक्नोति किं शिक्षायाः विषये चतुर्णां पाठ्यक्रमरूपरेखाणां कृते भवन्तः विशिष्टानि अनुशंसाः का सन्ति। राष्ट्रीय शिक्षानीति कला एकं सशक्तं माध्यमम् अस्ति संस्कृते प्रचाराय प्रसाराय च एकं शक्तिशाली माध्यमम् अस्ति। कला सांस्कृतिक जागरूकतां समृद्धयन्ति समुदायं वर्धयन्ति व्यक्तीनां संज्ञानात्मक रचनात्मकं वा क्षमतां वर्धयन्ति व्यक्तिगत सुखस्य मौलिका च सन्ति। अतः व्यक्ति आदि सुखाय प्रारंभिक बाल्यकालात् एव सर्वेषु शिक्षा स्तरेषु कला शिक्षा प्रारब्धव्या। ये कला तत्र संस्कृतस्य ये षष्ठी कलाः अस्माभिः अस्माकं शास्त्रेषु वर्णनम् अस्ति तेषां व्यावहारिकपक्षं वयं कथम् उपयोगं कर्तुं शक्नुमः तस्यापि उद्देश्यः भारतीयभाषाणाम् उपेक्षायाः परिणामः किम् अस्ति भारतीयभाषाणां यत् उपेक्षा जाता अस्ति तस्य परिणामः किम् अस्ति
भाषाणां भाषाविदां च उपेक्षा कारणात् विगत 50 वर्षेषु 220-200 भाषाः नष्टाः अभवन्। विगतेषु 50 वर्षेषु यूनेस्को संस्थायाः भारतस्य 97-100 भाषाः विलुप्ताः इति घोषिता। 197 भाषाएं विलुप्त हो चुकी हैं, ये यूनेस्को ने घोषित कर दिया है। समृद्ध भाषा सांस्कृतिक व्यंजनानां संरक्षणाय अभिलेखार्थं च केऽपि उपायः न क्रियते। कोऽपि उपायः न प्रचलति तेषां संरक्षणस्य कृते वर्तमाने अपि कोऽपि प्रयासः नैव दृश्यते। अगर एवमेव यदि क्रमः प्रचलितं भविष्यति तर्हि अनेकाः भाषाः अग्रेपि एवमेव क्रमेण लुप्ता भविष्यन्ति। तेषु विद्यमानं ज्ञानं, तेषु विद्यमानं ज्ञानस्य निधयः तेषां साकमेव गमिष्यन्ति। ये जनाः तस्य प्रयोगं कुर्वन्ति, यथा यथा ते जनाः संसारात् गमिष्यन्ति भाषा अपि तेषां साकमेव गमिष्यति। तस्य कृते अस्माभिः प्रयासः करणीयः। तेषां विलुप्ततायाः मुख्य कारणानि कस्यापि शिक्षास्तरस्य अपलोकाय भवतः। यतोहि तेषां भाषाणां विलुप्तायाः मुख्य कारणमस्ति शिक्षायाः कस्मिन्नपि स्तरे तेषु तासु भाषासु विद्यमानस्य ज्ञानस्य उपयोगः नास्ति। यदि कुत्रचित् अपि भाषायाः कस्यामपि भाषायाः केनापि रूपेण तस्य ज्ञानस्य यदि उपयोगः भवेत् तर्हि सा भाषा विलुप्ता भवितुं न शक्नुवन्ति। काका अपेक्षाः संस्कृतस्य भाषायाः कलायाः संवर्धनस्य च तत्सर्वं प्रतिपादितं। सम्प्रति उच्चमाध्यमिकस्तरे शिक्षणशास्त्रीयप्रक्रियाः काः प्रस्ताविताः सन्ति तथा तासां प्रतिफलानि कानि कानि, तो एतत् सर्वं प्रतिपादयितुं अहं सादरं निवेदयामि। यतोहि कालः अपि अधिकः अभवत्, तो ललित महोदयः आगच्छति साक्षात् उच्च माध्यमिक स्तरे प्रस्ताविताः शिक्षणप्रक्रियाः तथा च प्रतिफलानि इति विषयम् अधिकृत्य विषयम् उपस्थापयति ललित महोदयः। भुज वदनावदनाम्बुजे सर्वदास्माकं सन्निधिं क्रियात्। प्रशिक्षण कार्यक्रमस्य द्वितीये सत्रे भवतां सर्वेषां स्वागतम्। अस्मासु बहवः तादृशाः यही पूर्वमपि प्रशिक्षणं प्राप्तमस्ति। वयं सर्वेपि स्वस्वविद्यालयं गच्छामः, तत्र पाठयामः। अस्माकं पार्श्वे उपाधयः तु बहवः सन्ति। यथा कश्चन आचार्य अस्ति, शास्त्री तु सामान्यम् आचार्य अस्ति, PhD अस्ति, नेट् सेट् बहु किमपि अस्ति। परन्तु यदा प्रातःकाले अस्माकं परिचयः जातः, कक्षायामपि भवति, प्रायः छात्राः कुर्वन्ति। कश्चन उक्तवान् मम नाम ललितः, एकः परिचयः एव। द्वितीयम् अहं ललितः। तृतीयं ललितः इति मम संज्ञा। अनन्तरं केचन तथा प्रातः आगतः। वस्तुतः किमस्ति, यदा कक्षायां वयं पाठितुं गच्छामः तत्र अस्माभिः विद्वता प्रदर्शनं न करणीयमस्ति कदापि। यतोहि छात्राणां तु भवन्तः किमपि वदन्तु, तेषां बुद्धौ यः सरलविषयः स एव आगच्छति। पुनः कठिनं यदि किमपि वयं वदामः, यथा भवतः ग्रामः कुत्र अस्ति, एकः प्रश्नः। सामान्यः छात्रः एवं वक्तुं शक्नोति, ग्रामः इत्युक्ते गाँव, सः जानाति सर्वं सामान्येन। परञ्च एतं प्रश्नं वयं भिन्नरूपेण पृच्छामः, कः वास्तव्यः, तर्हि तस्य काठिन्यं भविष्यति। अतः तथा न भवेत्। अतः एव अहम् आरम्भे एव निवेदनं कृतवान्, केषाञ्चित् तु प्रथमाभ्यास प्रशिक्षणवर्गः अस्ति, केषाञ्चित् पूर्वमपि। केचन भवत्सु तादृशाः अपि उपविष्टाः सन्ति ये मम प्रशिक्षणं कारितवन्तः। अद्य अहम् अत्र अस्मि, सः भिन्नः विषयः। तर्हि एकं तु अस्मासु बहवः अत्र उपविष्टाः सन्ति, तादृशाः के सन्ति ये माध्यमिक विद्यालये पाठयन्ति, मिडिल स्कूल में जो पढ़ाते हैं, तादृशाः के। अन्ये तु सर्वे उच्च विद्यालयेषु पुनः वरिष्ठ विद्यालयेषु। अस्तु, वयं तत्र संस्कृतं पाठयामः, माध्यमिक विद्यालये हिन्दीमपि पाठयामः, तत्र तु विषयद्वयं पाठनीयं भवति, अन्यत्र तु संस्कृतमेव।
यदि कश्चन अध्यापकः नास्ति तस्य विषये अपि तत्र सः भिन्नः विषयः, परं च तत्र सर्वकारी रूपेण या आज्ञा अस्ति तथा तत्रैव निर्मितमस्ति अस्माकं प्रारम्भः। अस्मासु तादृशः कति सन्ति ये प्रश्नपत्र निर्माणं स्वयमेव कुर्वन्ति? एकवारं हस्तम् उपरि कुर्वन्तु। तर्हि प्रतिदिनं समूहे आगच्छति, प्रश्नपत्रम् अस्ति चेत् प्रेषयन्तु। तर्हि सः कः? संस्कृतस्य एव न अन्येषां विषयाणामपि न, अन्येषाम् आगच्छति, सः तु भिन्नविषयः, सः तस्य विषयः नास्ति। आपाततः सः आङ्ग्लं पाठयति अथवा सामाजिकम् अध्ययनं पाठयति, तस्य तत्र सौविध्यं नास्ति। सः तथा याचते चेत् तत्तु वरं। संस्कृतं पाठयति, पुनः प्रश्नपत्र निर्माणं न करोति, समूहे प्रतिदिनं FA2 अस्ति, FA3 अस्ति, यदि अस्ति प्रेषयतु। अस्मासु बहवः सन्ति तादृशाः। परीक्षां कुर्वन्ति, यत् सम्यक् स्थापितवान् प्रश्नपत्रं सम्यक् बहुविकल्पाः आगच्छन्ति। एकवारं वस्तुतः अस्माकं माध्यमिकविद्यालयेषु यस्मिन् कस्मिन्नपि विद्यालये वयं पाठयामः, तत्र सर्वेषामपि विषयाणां प्रतिफलानि स्थापितानि सन्ति। कश्चन यदि आगच्छति, ऑब्जर्वर आगच्छति, डिप्टी डायरेक्टर आगच्छति, सः आगत्य पृच्छति लर्निंग आउटकम्स कुत्र सन्ति इति तेषां प्रश्नः भवति एव सर्वदा। किम् अस्माभिः तानि सर्वाणि अपि प्रतिफलानि पठितानि सन्ति? ये माध्यमिक स्तरे वस्तुतः संस्कृतस्य तु न सन्ति एव तत्र। अतः संस्कृत अध्यापकं कश्चन पृच्छति एव न आगत्य। कलाध्यापकः, शारीरिक शिक्षा अध्यापकः तान् न परं च यथा हिंदी भाषायाः तत्र लर्निंग आउटकम्स सन्ति, पुनः आङ्ग्लभाषायाः अपि सन्ति, तथैव संस्कृतस्यपि वस्तुतः भाषा कश्चन विषयः नास्ति तत्र। भाषा तु भाषा अस्ति, सा कथं पाठनीया, सा हिंदी भाषायामपि तदैव अस्ति, आङ्ग्ले अपि तथैव अस्ति, संस्कृते अपि तथैव अस्ति। यथा पूर्वं महोदयस्य प्रश्नः आसीत्, यदा B.Ed मध्ये संस्कृतं भवति तत्र विषयाः किं परिवर्तिताः भविष्यन्ति? न, विषयाः तु ते। विद्यालय प्रशासनम् अस्माभिः B.Ed कक्षायां पठितं, यदि कश्चन आङ्ग्लमाध्यमेन पठति विषयः तु सः एव, तत्र भाषा भिन्ना भविष्यति, सः एव विषयः अस्ति। अस्माकं भाषा संस्कृतं भवति, यदि कश्चन आङ्ग्लभाषायां करोति तस्य भाषा आङ्ग्लं भवति। अतः भाषा पाठने अस्माकं विषयाः भिन्ना भिन्ना न सन्ति। ते तु यथा लर्निंग आउटकम्स तु सामान्येन अस्माकं तु सर्वेषां तथा परिवर्तितानि न भवन्ति एव। तत्तु यथा आङ्ग्लभाषायाः तथैव संस्कृतस्यपि तथैव हिन्दीभाषायाः अपि। परं च अस्मासु बहवः तादृशाः सन्ति, अहमपि तादृशेषु एव अस्मि। वस्तुतः अहम् अत्र रिसोर्स पर्सन अपि अस्मि, पुनः ट्रेनिंग कर्तुम् अपि आगतवान् अस्मि। मम कृते दायित्वं द्वयम् अस्ति अस्माकं जिल्लातः, देवरिष्टि अपि तथैव अस्ति। तर्हि अस्मासु के तादृशाः सन्ति ये तानि प्रतिफलानि पठितवन्तः इदानीं पर्यन्तं? प्रायः 5-6 वर्षाणि जातानि सन्ति। अत्रि जी पठितवान् अस्ति। आप लोगों में से बहवः तादृशाः सन्ति जिन्होंने प्रतिफलानि पठितानि सन्ति। चार्ट अस्ति कक्षायां, एक बार हस्तम् उपरि कुर्वन्तु कृपया। किम् अस्माकं प्रश्नपत्र निर्माणं तदाधारीकृत्य भवति? अस्माकम् अपेक्षा का अस्ति? वयं किं पाठयामः? छात्रः किम् इच्छति? सर्वेषां विषये महती समस्या सर्वत्रैव। वयं तु तथैव प्रश्नपत्र निर्माणं यदि कुर्मः, सामान्येन तदेव अस्ति, लता शब्द अस्ति, पठ धातु अस्ति, अंकत्रयमस्य परीक्षा समाप्ता। महोदय 2018 या 19तमे वर्षे सर्वकारेण विभागे पत्रं निष्कासितमस्ति। वदामि, प्रतिफलानि आधारीकृत्येव अस्माकं प्रश्नपत्र निर्माणं भवेत्। यदि प्रतिफलानि आधारीकृत्य प्रश्न निर्माणं न कुर्मः चेत् प्रतिफलानां कथम् अस्माकं कृते प्राप्ति भविष्यति? अस्माकं लर्निंग आउटकम्स किमर्थं सन्ति? अद्यत्वे सर्वकारः अपि किमर्थं तथैव अधिकं बलं ददाति? यः कोऽपि अधिकारी आगच्छति सः तथैव पृच्छति, हाँ जी कुत्र अस्ति? एकवारं यदा भवन्तः गच्छन्ति तत्र एकवारं
पठन्तु तत्र गत्वा पुनः अस्माकम् अत्र यादृशं प्रशिक्षणमस्ति सः तत् प्रशिक्षणं तु प्रायः 9वी 10वी कक्षायां ये पाठयन्ति तेषां कृते अस्ति, एलिमेण्टरी नास्ति अस्माकं कृते, सामान्यं तत्। पुनः अद्यत्वे सर्वत्र समस्याः सन्ति। अस्तु, मम एकः प्रश्नः, इदानीं भवन्तः सर्वेपि प्रौढाः, सर्वेपि अध्यापिकाः, इदानीं चिन्तयन्तु भवन्तः सर्वे अध्यापकाः न, भवन्तः अभिभावकाः, माता पिता किमपि चाचा किमपि अस्ति, भवतां मनसि का चिन्ता अस्ति स्वस्य सन्ततेः विषये, पुत्रः पुत्री वा बालकस्य विषये का चिन्ता अस्ति? सः विद्यालये अस्ति, इदानीं पठति, तत्रापि 9वीं कक्षायाम् अस्ति, 10वीं कक्षायाम् अस्ति, तृतीयायाम् अस्ति, चतुर्थ्याम् अस्ति, अभिभावकरूपेण अस्माकं का चिन्ता अस्ति? मम विषयः, अतः अहं निवेदनं करोमि, कृपया वदन्तु। यदि भवन्तः न वदिष्यन्ति तर्हि कथं ज्ञानं भविष्यति, पुनः विषयः तत्रैव भवति। अतः वर्तमान समाजः बालचिन्तितः समाजः अस्ति, सर्वेषाम् अस्माकं यत् किमपि अस्ति बालानां कृते एव अस्ति अभिभावकरूपेण। तर्हि अस्माकं चिन्ता अस्ति पितारूपेण वा मातारूपेण वा, अस्माकं चिन्तनं बालकस्य कृते अस्ति अभिभावकरूपेण। पुनः यदा अहम् अध्यापकः तत्रापि किञ्चित् अस्ति, परन्तु पुत्रः यदा 10वीं कक्षायां सः आगच्छति, तस्य परीक्षापरिणामः बोर्ड् द्वारा आगच्छति, तदा अस्माकं चिन्ता भवति। तथा किमपि चिन्ता एव नास्ति। अतः अस्माकं वर्तमानसमाजः बालचिन्तितः समाजः अस्ति, बालानां विषये महती चिन्ता अस्ति सर्वत्रैव। अस्माकं प्रशिक्षणमस्ति, कस्य कृते अस्ति? बालानां कृते एव अस्ति। वयं सर्वं तत् गृहनिर्माणं वा एव सर्वेषां चिन्तनम् इदानीं जायमानम्। किमर्थं चिन्ता? किम् अस्माकं पिताजी अपि एतादृशीं चिन्तां कृतवान्? कदाचित् स्वास्थ्यविषये भवति, यदा सः लघुबालः अस्ति तदा तु स्वास्थ्यविषये तस्य चिन्ता अस्ति, यदा विद्यालयं गच्छति तदा अङ्कानां विषये अस्ति। पुनः एतादृशी समस्याः बहु, तेषां तथा चिन्तनं तु चलति एव सर्वत्र। पूर्वं यदा वयं बालाः यदा आस्मः वयं, किं तदानीमपि अस्माकं कृते तादृशी एव चिन्ता अभिभावकानां भवति स्म? तर्हि चिन्ता किमर्थं? चिन्तायाः कारणं किम् अस्ति? चिन्तायाः कारणं किमर्थं चिन्ता अस्ति अस्माकं? उज्ज्वल भविष्य के बारे में, उज्ज्वल भविष्यस्य विषये अस्ति। अन्यत् सामाजिक रूपेण दक्षता, सामाजिक रूपेण दक्षता भवेत् तस्य। अन्यत् किमपि? अभिभावकः चिन्तयति यत् मम बालकस्य सामाजिक विकासः भवेत्, विद्यालये गत्वा सा अधिकान् अंकान् प्राप्तं करोति, अनन्तरं सा अग्रे भविष्यति, तस्य आर्थिक विकासः अपि भविष्यति, तस्य वस्तुतः सम्यक् उक्तवान्। यथा भवतः चिन्तनं तथैव ममपि। किं भवतः पितुः चिन्तनमपि तादृशमेव आसीत् यदा भवान् पठति स्म? समयानुसारेण तेषामपि चिन्तनम् आसीत्। समयानुसारं परिवर्तनमस्ति। किमर्थं परिवर्तनमस्ति? चिन्तायाः कारणमस्ति पाश्चात्यसंस्कृतेः प्रभावः। चिन्तायाः मुख्यं कारणमस्ति पाश्चात्यसंस्कृतेः प्रभावः। सामान्यतः अस्माकं जीवने तदेव वदामि अहं। चिन्तायाः कारणं पाश्चात्यसंस्कृतेः प्रभावः कुत्र दृश्यते। इदानीं भोजने भवन्तः स्वयमेव पश्यन्तु, तत्रापि अस्ति। पुनः अग्रे यदि वयं गच्छामः वेशभूषायां, तथापि तत् परिवर्तनमेव अस्ति। इदानीं इलेक्ट्रानिक्स् उपकरण उपयोगे तेषां, तत्रापि अस्माकं चिन्ता अस्ति। अतः एतेन कारणेन किं भवति? अस्माकं शिशोः विकासस्य अवरोधः भवति। समाजे या स्पर्धा प्रचलति इदानीं, कारणं तदपि अस्ति। न महोदय, यदा भवतः बाल्यकालः आसीत्, इदानीं किं तदानीं प्रतियोगिताः न आसन् वा? वयं सामान्यतः सर्वकारीयविद्यालयेषु तु तादृशी स्थितिः न्यूनता दृश्यते, परञ्च ये
सर्वकारीय विद्यालये न सन्ति तेषाम् अभिभावकानां स्थितिः दृश्यन्तु भवन्तः कीदृशी अस्ति तत्र छात्राणाम् उपरि कीदृशः प्रभावः कीदृशः तेषाम् उपरि इति दबावः अपि भवति। तर्हि एतस्य कारणं किम् अस्ति? कारणं तु एवमस्ति तेषाम् अपेक्षा अधिका अस्ति। तदेव अपेक्षायाः कारणं किम्? अधिका अपेक्षा अस्ति यद् अधिकान् अंकान् प्राप्त्वा सा कस्मिंश्चित् एतादृशी संस्कृतिः कुतः आगता? एतादृशी संस्कृतिः तु अस्माकमपि पाश्चात्य संस्कृतिः अतः मुख्यं कारणं तु इदेव एतस्य प्रभावकारणात् एतस्य प्रभावकारणात् वस्तुतः अस्माकं शिशोः सम्पूर्णः विकासः न जायमानः अस्ति। एतत् नास्ति महोदय, आवश्यकता अस्ति एवं महोदय आवश्यकता केन उत्पादिता? अस्माभिः उत्पादिता था। केन प्रकारेण सर्वकारीय सेवा आप्नुयात्? द्विपक्षः अस्ति। यदि ज्ञानाय शिक्षां स्वीकुर्वन्ति तदा तादृशी स्थितिः न भवति। परञ्च इदानीं वयं स्वकीय आजीविका निमित्तमपि शिक्षां स्वीकुर्मः। अनेन कारणेन अपि अपेक्षा जाता। पुनः पाश्चात्य संस्कृति यद् भवता उच्यते, पाश्चात्य संस्कृतेः अपि भागद्वयं चिन्तयामः। एकं तु विपरीतं, मानवतायाः यद् विरोधी पक्षः अस्ति, द्वितीयपक्षः अस्ति यथा विज्ञानमस्ति। तर्हि विज्ञानस्य युगमस्ति, विज्ञानस्य युगे पाश्चात्याः अपि अनुकरणीयाः भवन्ति। तैर्यद् दत्तं यथा कंप्यूटर अस्ति, संगणकयन्त्रम् अस्ति, अस्माकं भारतीयानाम् आविष्कारः तु नास्ति एव, पाश्चात्यानामेव आविष्कारः। अन्ये अपि बहवः तथा पदार्थाः भवन्ति ये अस्माभिः प्रयुज्यन्ते। अतः पक्षद्वये अपि यदि चिन्तयामः तर्हि तत्र यः अनुकरणीयः पक्षः अस्ति सः पक्षः तु श्लाघ्यः पक्षः वर्तते। परन्तु यद् श्लाघ्यः नास्ति, अश्लीलतापूर्णमस्ति अथवा तेषां यद् सांस्कृतिकं यद् भवति आज जीवनस्य यः शैली अस्ति सा शैली अस्माभिः नानुक्रियते, तर्हि तत्र अस्माकं जीवनं न चलति। तद्वयं जीवामः। अतएव अहम् आरम्भे उक्तवान्, यदि अस्माकं कुत्रापि चिन्तायाः कारणम् अस्ति तदस्ति पूर्वं तु भोजने, यदा सः लघु भवति तदा। अनन्तरं यदा सः किञ्चित् प्रौढः भवति तर्हि तस्य वेशभूषायामपि अस्माकं चिन्तनं भवति। अनन्तरं इदानीं भवन्तः उक्तवन्तः मोबाइल अस्ति अस्माकं पार्श्वे, परञ्च अस्माकं पुत्रस्य पार्श्वे अपि अस्ति। मम चिन्ता अस्ति एतस्य सम्यक् प्रयोगं कुर्यात्। भारतीय संस्कृतौ यदि अनुसरणं कुर्मः वयं, भोजनस्य चिन्ता तु तत्रापि भवितुम् अर्हति। न महोदय, विषयः स न। भोजनम् इत्युक्ते तथा भोजनं न वदामि अहं तु। सात्विकम् अस्ति वा, कीदृशम् अस्ति, तस्य पद्धतिः कीदृशी अस्ति, तस्य संस्कारः पद्धतिविषये चिन्ता आवश्यकी। तदेव परञ्च यदि तादृशः एकः भिन्नः पक्षः यथा विज्ञानं विषये गिरिराज्य उक्तवान्, सः भिन्नः विषयः तत्र वयं पृष्ठे स्मः। परञ्च अन्यत्र कुत्रचित् तु वयम् अग्रे स्मः। परं तत्रापि अस्माकं संस्कृतौ अस्माकं बालस्य उपरि पाश्चात्य संस्कृतेः प्रभावः दृश्यते एव सर्वत्र। तद् वयं जानीमः, तदपि अङ्गीकुर्मः वयम्, अस्ति तादृशः प्रभावः। तेन कारणेन बालकस्य समग्र विकासः अवरुद्धः भवति। कथं चेत् इदानीम् अस्माकं बालः एतस्य यन्त्रस्य उपयोगं करोति पठने। सः विद्यालयात् आगच्छति, फोन स्वीकरोति, अनन्तरम् एतेनैव सर्वं पठति। पुनः सः कार्टून् इत्यादिकं पश्यति। तेन तस्य शारीरिकह्रासः तु भवति इति वयं जानीमः, सर्वदैव भवति। अनन्तरं तस्य उपनेत्रं भवति, पुनः अग्रे अपि समस्या भवति। अतः तस्य विकासस्य अवरोधः भवति एव, शारीरिकं वा मानसिकं वा। बौद्धिक विकास भी हो रहा है। बौद्धिक विकास भी महोदय, इदानीं भवान् शिक्षा राष्ट्रीय शिक्षा नीति विषये भवान् इदानीं पठितवान्। तत्र अस्माकं चिन्तनम् अस्ति बालस्य समग्र विकासः भवेत्। बौद्धिक विकासः पर्याप्तः नास्ति, सर्वं द्रष्टव्यम् अस्माभिः। बौद्धिकं यदि तथापि चिन्तयामः तत्रापि सात्विकता नास्ति बौद्धिक विकासे।
तत्रापि तामसिकता दृश्यते। इसलिए कह रहा हूँ महाराज कि इस समय मैं भी अभी एक बच्चे का बाप हूँ, 2 बच्चे हैं एक्चुअली, और दोनों बच्चे साथ साथ पढ़ रहे हैं। उनके बचपन में देखता हूँ और अपने बचपन को याद करता हूँ, बहुत अंतर है, बहुत ज्यादा। जितना अभी मेरी बेटी 3rd क्लास में 4th क्लास में पढ़ती है, उसका बौद्धिक विकास देखता हूँ और अपने आप को याद करता हूँ, तो बहुत पीछे थे हम उनके मुकाबले। मैं भी तो दो एक वो छोटा सा प्रश्न इस पर ही जी भाई साहब के जी ऊपर। जी जी 2 मिनट देंगे अच्छा ना कुछ वो? भी है अगर चर्चाएं बस्ती में होता होता तो किमपि न वदिष्यामि। 2 मिनट देंगे तो ऐसे जी बोलिए। आरपी बोले तो कृपया मम निवेदनम् अस्ति एतावदेव अस्ति, कृपया भवन्तः संस्कृतेन वदन्तु, तेन वातावरणमपि उत्तमं नहीं, भवति। उसके बारे में 2 मिनट से 2 मिनट फिर आप मेरे को टोक देंगे और आप विद्वतगण है, आपका धन्यवाद बहुत बहुत। मेरी बात सुन लेना 2 मिनट के लिए। बहुत अच्छा रुचिपूर्ण चला हुआ है, लेकिन जब इसमें हंसी मजाक नहीं होगा ना तो नींद आ जाएगी, इसलिए थोड़ा हंस लो। हमारी वर्कशॉप है, वर्कशॉप में बहुत अच्छे ये इन्होंने जो भी पहले आरपी आए हमारे, बहुत अच्छी बातें कही। फिर कई बार क्या होता है ना कि फिल्म लगी है तो 3 घंटे बच्चा टक, और जब हम लोग कोई मंत्र बोलने लगते हैं तो बच्चा बोलता है पापा सो जाए, नींद आती है। इसलिए इसको रुचिपूर्ण किया है भगवान आपने। अब हाँ जरूरी, मैं इस वक्त जो हूँ आपके बीच में विदूषक बन के आया हूँ, ठीक है जी। एक नाटक में होता है ना विदूषक। आप मेरा सौभाग्य है 1990 में मैंने अपनी ये जॉब जो वो शुरू की थी संस्कृत में। JPT रहा पहले, लेकिन शास्त्री हमारे माननीय जो प्रधानाचार्य महोदय हैं सोन विनाश जी, बड़ा सौभाग्यशाली हूँ कि ऐसे ही जैसे आरपी आज ओमकार वर्मा जी और अपने अरविंद जी का नाम लिया, तो ये सुमन मिनास जी यहाँ TTI हुआ करते थे। और संस्कृत की वर्कशॉप लगी 1994-95 में जब सर्व शिक्षा अभियान आया, तो हमारे शास्त्री वर्ग ने जैसे अभी बैठे थे ना, मेरे घंटे में मेरे को उबल जैसी लग रही थी, समझ सब कुछ आ रहा था। ओमकार वर्मा जी ने एक बड़ी बात बोल दी कि सर हमें कुछ पता नहीं लग रहा था, जब वो बोला कि ओमकार जी अब बोलेंगे तो पता लगा। मैं ये चाहूँगा कि 3री कक्षा से और जो 10th तक अभी है, +2 तक हम लोग मांग कर रहे हैं कि संस्कृत हो, लेकिन उसका जो हमारा बेसिक है, जो ये भाई साहब ने इन्होंने बोला ना कि मेरे बच्चे और मेरे से रिक्वायर करते हैं। जब मैंने 10th पास की थी 1984 में, और जब मैं शास्त्री करने आया तो सच में कहता हूँ महानालायक। पहली बार जब दयानंद मठ हमारे ये चंबा में संस्कृत महाविद्यालय था, और मैं जब 10th करके आया, लायक था, 15 श्लोक याद थे कंठस्थ, और 10th पास हो गया। बुरा नहीं मनाया, आज भी वही स्थिति है। लेकिन जब मैंने शास्त्री में, जब मैं 1984-85 में आया, गायत्री मंत्र याद करने के लिए मेरे लिए 4 दिन लगे थे। स्टैंडर्ड देख लो हमारा और अब का बच्चे का। अब हम जो भी बात करते हैं, बड़े भाई यहाँ जो भी बात बोल रहे हैं हम लोग मान रहे हैं, लेकिन इसको सरलीकरण करेंगे नहीं करेंगे तो जो तक्षशिला या जितने भी नालंदा विश्वविद्यालय जो 6-6 महीने तक जलते रहे, सोचिए हमारा कितना हमारे अंदर था प्राचीन संस्कृति में। लेकिन जैसे ये लॉर्ड मेकाले वगैरह वगैरह वगैरह, नाम नहीं लूंगा, आए ना वस्तुतः किमस्ति। धन्यवाद महोदय, मम विषय समाप्तः भवति, भवान् उपविशतु। सर्वे वदन्ति, बहुत कुछ है, सर्वे वदन्ति। महोदयः सः अस्माभिः न वक्तव्यः, वो तो प्रधानाचार्य जी भी अभी सुबह बोल कर गए, अस्माभिः संस्कृतेन वक्तव्यः, सब कुछ तदैव ज्ञानं भविष्यति। मुख्य विषय एषः नास्ति, मुख्य विषय ये नहीं है कि संस्कृत में क्या है, मुख्य विषय यह है ज्ञाने धर्मा उत्प्रयोगे। अस्माकं ज्ञानम् अस्ति नास्ति सः भिन्न विषयः, परं अस्माकं प्रयोगे संस्कृतम् अस्ति नास्ति सः विषयः चिन्तनीयः। उभयो महोदयो उत्तरम् अहं ददामि। एकस्यां पङ्क्त्यां महोदय उक्तवान् कि मम बालिका बौद्धिकरूपेण उच्चस्तरीया, अहं निम्नस्तरीयः। महोदय से प्रश्नः उभयोः उत्तरं तस्मिन् काले भवतः पार्श्वे वातावरणं नासीत्, इदानीं तस्याः पुत्र्याः पार्श्वे वातावरणं वर्तते इति कारणं। प्रश्न यही था कि ये वातावरण अस्माकं कहाँ से हुआ? क्षमता तस्मिन् काले उत्पन्ना उच्चस्तरीया आसीत्, परञ्च तस्मिन् काले सः ज्ञानं न प्राप्तम् अस्माभिः, इदानीं प्राप्तं विलम्बेन। तत्र कः दोषः? अस्माकं अध्यापकानां, अस्माकं गुरूणां, परन्तु अस्माकं वस्तुतः भवत्सु तादृशाः कति सन्ति
ये इदानीम् इच्छन्ति शास्त्रीणां भर्ती यथा नियमः पूर्वमासन् तेषाम् आधारेण भवेत्। केषां चिन्तनं तथा अस्ति होनी चाहिए पूर्वं हाँ पूर्वं ये नियमाः आसन् नहीं केषां चिन्तनम् अस्ति नहीं मम प्रश्नः अस्ति अनन्तरम् अहं तत्रैव आगच्छामि। बहु उत्तमं भवन्तः इच्छन्ति मम पुत्रस्य बौद्धिक स्तरः तत्र अस्ति शास्त्री महोदयस्य बौद्धिक स्तरः तत्रैव भवेत्। किमर्थं नूतन नियमेषु अस्माकं न भवेत्? किमर्थं न भवेत्? वयं वस्तुतः एतत् वदामः मम पुत्रः तत्र गच्छेत् तस्य पुत्रः तत्र अहम् अत्रैव अस्मि मम बौद्धिक स्तरः अत्र पर्याप्तम् अस्ति। किमर्थं न पर्याप्तम् अस्ति? नहीं एवं मैं पृष्ठवान हूँ इसलिए ऐसा चाह रहा हूँ। उसमें एक अलग बात है कि मेरे कुछ मित्र ऐसे हैं जो अभी तक बेचारे भर्ती नहीं हो पाए हैं कारण कि इस नियम के कारण, इसलिए मेरी सहानुभूति उनके प्रति। बाकी ऐसा संजीव महोदय किमपि वदति? तत्र B.Ed सार्धं भवतु इति वयं शिक्षाशास्त्रं परे न कुर्मः नाम भिन्नं न कुर्मः इति, परञ्च यथा पारंपरिक शिक्षा विषये चलति कारणं विषयः अन्यत्र गमिष्यति अतः अधिकं न वदामि। पारंपरिक शिक्षायुक्तं शिक्षाशास्त्रं सहितं नाम B.Ed सहितं भवेत् इति मम कथनम्। अतः अहं पूर्वम् उत्थितवान् अपि अस्मि यत् पूर्वं स्पष्टीकरोमि। सम्यक् बहु सम्यक्। तथैव अस्ति तत्तु सः तु भिन्नः विषयः सर्वकारः यथा करोति वयम् अङ्गीकुर्मः।